ते दुर्जनाः यमसदनं प्रति आनेतव्याः। तर्हि के न आनेतव्याः? ये निरन्तरं भगवन्नाम उच्चरन्ति परमात्मानं स्मरन्ति च ते कदापि यमसदनं प्रति न आनेतव्याः। तर्हि कीदृशं नाम, कीदृशं भगवन्नाम उच्चरितव्यम्? यानि नामानि गौणानि विख्यातानि महात्मनः इति महाभारतोक्तदिशा भगवतः सर्वाण्यपि नामानि गुणप्रधानानि एव। प्रत्येकस्मिन्नपि नामनि वैशिष्ट्यमस्तेव। अजामिलः नारायण इति उच्चारणं कृतवान् इति सर्वैरपि सदा नारायण इत्येव उच्चारणं कर्तव्यम् इति नियमो नास्ति। कमलनयन वासुदेव विष्णु धरणिधराच्युत शंख चक्रपाणे भव शरणमितीरयन्ति ये वै द्विजभटधूरतरेण तान पापान्। भगवन्नामानि अनन्तानि सन्ति। कमलनयन वासुदेव विष्णु धरणिधर अच्युत इत्यादीनि नैकानि नामानि भगवतः प्रसिद्धानि। तत्तत् काले यानि नामानि स्मृतिपथे समायान्ति तेषां नाम्नाम् उच्चारणेन समस्तानां पापानां परिहारः भविष्यति। तत्तादृशः पुरुषः सज्जनः भक्तश्च भवति। अतः तं पुरुषं यमसदनं प्रति न आनयन्तु इति आदिशति। इति एवमादयः नैके सन्देशाः विशिष्टाः षष्ठस्कन्ध भागवते अस्माभिः ह्यस्तने श्रुताः। अद्य पुनः सप्तमस्कन्धस्य सारांशं श्रावयति तत्र भवान् विद्वत्तल्लजः प्रोफेसर रामविठलाचार्य महोदयः। अयञ्च विद्वान् बेंगलूरु नगरस्थे पूर्णप्रज्ञ संस्कृत स्नातक स्नातकोत्तर अध्ययन केन्द्रे न्याय वैशेषिकयोः प्राध्यापकः आसीत्। इदानीं सेवानिवृत्तः अस्ति। विशिष्य अस्मद्गुरुचरणानां श्री विश्वेशतीर्थ श्रीमच्चरणानां प्रिय शिष्यः तेषाम् अन्तेवासी च। अनेन विदुषा कृष्णानुग्रह प्रशस्तिः मान्यराज प्रशस्तिः इत्येवमादयः नैके पुरस्काराः तत्र तत्र संस्थाभिः प्रदत्ताः स्वायत्तीकृताः सन्ति। अपि च माध्वसमाचारः इत्यस्याः मासपत्रिकायाः इदानीमपि सम्पादकः विराजते। अपि च सद्विचार सेवा ट्रस्ट इत्यस्य मुख्यः कार्यदर्शी अयं विराजते। अनेन महानुभावेन अद्य यावत् 25 ग्रन्थरत्नानि विरचितानि सन्ति। तानि लोकार्पणीकृतानि च। अद्यापि अक्षरहार पब्लिकेशन्स् इति नामिकया स्वसंस्थया अनेके ग्रन्थाः अनेन महोदयेन सम्पादिताः। एवं पुनः तस्मिन् कर्मणि सम्पादनकर्मणि अयं महानुभावः विद्वान् तत्र निरतः अस्ति। प्रायः कर्नाटकराज्ये रामविठलाचार्यः इति नामधेयं न श्रुतवान् इति कोऽपि सज्जनः प्रायः न भविष्यत्येव इति अहं भावयामि। तत्तादृशस्य विदुषः दर्शनं तस्य वचसां श्रवणं तत्रापि भागवत सम्बद्धानां वचनानां श्रवणम् अस्माकं
महते भागधेयाय कल्पते इति अहं भावयामि। तत्तादृशस्य विदुषः चरणकमलयोः साष्टाङ्गपातं प्रणिपत्य स्वागतीकृत्य अहं प्रार्थये। सप्तमस्कन्ध भागवतस्य सारांश कथनेन अस्मान् सर्वान् अनुगृह्णातु भवान् इति। श्री गुरुभ्यो नमः। हरि ओम। जन्माद्यस्य यतोऽन्वयादितरतश्च अर्थेष्वभिघ्नस्वराट् तेने ब्रह्म हृदाय आदिकवये मुह्यन्ति यं सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्त्वकुहकं सत्यं परं धीमहि। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो ग्रन्थमुदीरये। वेद वेदांत शोधन संस्था तथा सुरभारती संस्थया अपि आयोजिते भागवत चिंतने ममापि कश्चन भागः संप्राप्तः इति अहं सन्तोष्य अस्मिन् कर्मणि प्रवृत्तः भवामि। एकघण्टा अवधौ सप्तमस्कन्ध सारांशः वर्णितुम् अशक्यः। तत्रापि मतिरपि ऊना कालोपि ऊनः, तथापि तत्र किञ्चित् प्रयतिष्ये। सप्तमस्कन्धे अस्माभिः सर्वैरपि विज्ञेयाः बहवः अंशाः सन्ति। तत्र प्रधान अंशम् एव अधिकृत्य किञ्चित् विचारविनिमयं करोमि। आरम्भे तावत् कश्चन महान् प्रश्नः परीक्षिता उपस्थापितः। एतावत्पर्यन्तम् अनेक स्कन्ध कथा सारांशः भवद्भिः श्रुतः, परीक्षिता श्रुता च कथा। तत्र भगवान् विष्णुः अवतीर्य दैत्यदानवान् संहरति, सज्जनान् उद्धरति, संरक्षति इति च शृणुमः। भगवान् कुतः दैत्यदानवान् संहरति इति प्रश्ने कृते वयमपि कञ्चन तिरस्कुर्मः, कञ्चन संहरामः, कञ्चन अभिनन्दामः। भगवते अपि एवमेव प्रवृत्तिः चेत् स कथं भगवान् भवितुमर्हति? कुतः दैत्यदानवान् भगवान् संहरति? उभयथा संहारः लोके भवति। द्वेषेण संहरति, सः किमपि कुर्यादिति भयेन संहरति। किं भगवतः दैत्यदानवेषु द्वेषः अस्ति अथवा दैत्यदानवेभ्यः भयमस्ति वा? उभयथापि न सम्भवति। भगवान् निर्दोषः इति श्रुतिः ब्रवीति। यस्य खलु रागद्वेषौ स्तः तस्य भयद्वेषादिकं भवेत्। त्रिगुणातीतस्य निर्दोषस्य पूर्णकामस्य सर्वत्र समस्य भगवतः कथं दैत्यदानवेषु द्वेषः, सज्जनेषु अनुरागः इति पृच्छति परीक्षितः। तथैव तस्य प्रश्नस्य विस्तारः भवति। भगवान् लोके नाना जीवान् सृजति। तत्र सुखदुःखादि वैषम्यं दरीदृश्यते। कश्चन सुखी, कश्चन दरिद्रः, कश्चन दुःखी, कश्चन रूपवान्, कश्चन कुरूपी इति। पूर्णानन्दः भगवान् यथा स्वयं पूर्णानन्दः, तथैव पूर्णानन्द प्रजाः कुतः न सृष्टवान्?
कुतः एवं वैषम्यादिकं तत्र कुरुते इति प्रश्नः। अस्य प्रश्नस्य गतिः कीदृशी भवति इत्युक्ते अस्यां कक्ष्यायां सर्वेषां विद्यार्थिनां विषमाङ्काः उपाध्यायेन प्रदत्ताः। कुतः उपाध्यायः सर्वेषां समान अंकान् न ददाति? सर्वेषामपि समान अंकप्रदाने सर्वे छात्राः तुष्टा भवेयुः। कुतः वैषम्यं अंकवैषम्यं कुतः करोति इति प्रश्ने कृते उपाध्यायः ब्रवीति मम अंकवैषम्यस्य आधारः उत्तरवैषम्यं। सर्वेपि एकधा एव न उत्तर लिखितवन्तः। उत्तरेषु वैविध्यस्य सत्त्वात् अंकेष्वपि वैविध्यं व्यत्यासः सञ्जातः इति। तदानीम् अस्माकं समाधानं भवति। अत्र उपाध्यायः किं करोति? उत्तरेषु एव व्यत्यासः अस्ति, परन्तु उत्तरेषु कुतः व्यत्यासः? छात्रेषु बुद्धिव्यत्यासः यतः। छात्रेषु बुद्धिव्यत्यासः अतः उत्तरव्यत्यासः, अतः अंकव्यत्यासः इति व्यवस्था। अत्र समाधानं भवेत् प्रष्टुः। भगवती विषये कर्मणः साधनानां वैषम्यात् सुखदुःखादि वैषम्यम्। साधनानि च कः कारयति? भगवान् एव कारयति। अतः सर्वैः अपि शुभ साधनानि एव कारयित्वा सुखमेव कुतो न दद्यात्? वयं सर्वत्र अस्वतन्त्राः, भगवान् एव स्वतन्त्रः, सर्वसमर्थः, सर्वशक्तः इति वदामः। जीवः पराधीनः इति च वदामः। अतः साधनानां कारयिता भगवान्। सर्वैः साधनान्येव कारयित्वा एकविधमेव सुखं सर्वत्र कुतो न दद्यात्? तत्र भगवान् ब्रवीति साधनानां व्यत्यासे जीवानां योग्यता व्यत्यासः कारणम्। जीवानां योग्यतासु व्यत्यास सद्भावात् साधनेषु व्यत्यासः भवति। साधनम् अनुसृत्य फले व्यत्यासम् अहं करोमि इति। तत्र योग्यता व्यत्यासः अपि परिवर्तनीयः भवेत् इति प्रश्नः अस्मासु उदेति। तच्च जीवानां स्वरूपभूता योग्यता। जीवाश्च अनादिनित्याः, अतः तेषां स्वरूपयोग्यता अपि अनादिनित्या। तत्र परिवर्तनं कर्तुं न शक्यते। तर्हि भगवान् सर्वसमर्थः इति मिथ्या, तत्र परिवर्तनं कर्तुम् असमर्थः सः इति प्रश्नः भवति। तत्र भगवान् अपि यथा राज्यपालो वा राष्ट्रपतिः वा प्रधानमन्त्री वा संविधानं पुरस्कृत्य तत्र प्रभुत्वं निर्वहति, एवमेव भगवान् अपि किञ्चन संविधानम् अनुसृत्य जगन्निर्वहणं करोति। संविधानं च किं? वेदाः। वेदेषु जीवस्य नित्यतया वर्णितः, जीवस्य नित्यत्वं वर्णितं। तथा च नित्यान् जीवान् तेषां योग्यतां यदि परिवर्तयामि तेषां जीवानां नाशः एव भवति। तदानीं जीवस्य नित्यत्वं वदतां वेदानाम् अप्रामाण्यं भवेत्। वेदस्य प्रामाण्यं यथा रक्षितव्यः भवेत्, रक्षितः भवेत्, तथा अहं जगतः प्रभुत्वं निर्वहामि इति भगवान् ब्रवीति। तर्हि भगवान् स्वतन्त्रः न। प्रधानमन्त्री संविधानाधीनः, राष्ट्रपतिरपि संविधानाधीनः, भगवान् अपि संविधानाधीनः। कथं सः स्वतन्त्रो भवति इति प्रश्नः भवति। तत्र वेदानुसरणं भगवता एव संकल्पितं। स्वसंकल्पः एव एवं वेदानुसारेण वेदस्य अप्रामाण्यं यथा न भवेत् तथा अहं जगत् निर्वहामि इति भगवतः एव संकल्पः। अत्र तु न्यायालय आदेशः संविधान अनुगुणं जगत्प्रभुत्वं निर्वहणीयम् इति प्रधानमन्त्रिणः, राष्ट्रपतेश्च, राज्यपालानां, मन्त्रिणां च न्यायालय आदेशः अस्ति।
इति कस्यचन आदेशमनुसृत्य भगवान् न संविधान अधीनः जातः, किन्तु स्वयमेव संकल्प्य संविधानानुगुणम् अहं जगत् निर्वहामि इति भगवतः एव संकल्पः। स्वसंकल्पानुसारेण वेदानुसारेण सः जगत् निर्वहति। अतः जगति जीवस्वरूपयोग्यतासु एव वैविध्यमस्ति। तच्च भगवता न विहितं। तत्र विद्यमानं योग्यता वैविध्यं कार्यकारी यथा भवेत् तथा भगवान् प्रेरयति, तावदेव। अतः जीवानां योग्यतासु व्यत्यासः अस्ति, अतः साधनेषु व्यत्यासः अस्ति, अतः सुखदुःखादि वैषम्यम् इति महान् प्रमेयः अत्र आरम्भे निरूपितः। अनन्तरं तत्र शिशुपालः श्रीकृष्णस्य यदा राजसूय मखे अग्रपूजा इति निर्णयः भवति, तदा शिशुपालः विरुध्यति, कृष्णं निन्दति। निन्दान्ते च कृष्णः शिशुपालं चक्रेण संहरति। ततश्च शिशुपालदेहतः किञ्चित् ज्योतिस्वरूपं चैतन्यं बहिर्गत्वा कृष्णे प्रविशति। तद्दृष्ट्वा धर्मराजस्य महान् संशयो जातः। मरणपर्यन्तं कृष्णनिन्दायां निमग्नः अभूत् शिशुपालः। कथं तस्य मरणोत्तरे कृष्णप्रवेशः इति तत्र शुकः ब्रवीति, तत्र नारदः ब्रवीति। तत्र शिशुपालशरीरे जीवद्वयमस्ति। एकः कश्चन द्वारपालकः जया अभिधः सनकादिभिः शप्तः, अपरः तत्र कश्चन असुरः। असुरस्य क्रिया निन्दनक्रिया, अतः निन्दनेन असुरः नरके पातितः। तस्य असुरेण सह यः भगवद्भक्तः जया नाम द्वारपालकः आसीत्, तस्य मोचनं, तस्य कृष्णप्रवेशः। तस्मिन् समये जयविजयौ शापग्रस्तौ पुरा हिरण्याक्ष हिरण्यकशिपुत्वेन जातौ इति प्रसंगं वदति। हिरण्याक्षः हिरण्यकशिपुः इति, हिरण्यकशिपुः यदा स्वकीयं पुत्रं भागवतं निर्वैरं प्रशान्तं द्विषति, तदा हिरण्यकशिपसंहारं भगवान् नरसिंहः करोति इति तत्र आरम्भे प्रसङ्गः भवति। कथं हिरण्यकशिपोः भागवते पुत्रे द्वेषः इति पृच्छति, तदानीं हिरण्यकशिपो प्रह्लादचरितं चरितस्य प्रस्तावः। हिरण्यकशिपुः घोरं तपश्चचार, ब्रह्मणा वरं लेवे। वरप्रकारस्तु सर्वैः ज्ञातः। कथञ्चिदपि कस्मिन्नपि देशे कस्मिन्नपि काले अहम् अवध्यः भवेयम् इति। तत्र कथं संहारः भवेत्, वधः भवेत् इति विचिन्त्य पट्टिकां रचयित्वा एवं एतैः वस्तुभिः एतस्मिन् देशे काले च मम मरणं मा भूत् इति परान् पृच्छति। अन्ते किञ्चित् संशयः जातः, मम पट्टिका बहिर्भूतेन निमित्तेन मरणं भवेत् इति। अतः भगवता ब्रह्मन् त्वया यत् सृष्टं तेन केनचिदपि मम मरणं मा भूत् इति चतुर्मुखब्रह्मणि सः परान् पृच्छति। तावत् वयं सर्वमपि शृणुमः, परन्तु तत्र किञ्चित् अधिकमस्ति। अहमेव ब्रह्मा भवामि इति ब्रह्म पदवीमेव हिरण्यकशिपुः पप्रच्छ इति पुराणान्तरेषु पठ्यते। अत्रापि सूचना दीयते। एतादृशम् अमूल्यं वरं लब्ध्वा देवलोकान् आविश्य देवान् सर्वानपि निर्गमय्य स्वयमेव तत्र उपविशति। तदानीं देवाः, नैके देवाः भीताः अन्यत्र गुप्ताः जीवितुमर्हन्ति। तदानीं सर्वाः देवताः भगवतः समीपं गत्वा हिरण्यकशिपुद्वारा यद् दौर्जन्यं प्रवृत्तं तस्मात् अस्मान् विमोचनं करोतु इति पृच्छन्ति। तदा भगवान् ब्रवीति, सः
श्लोकः अस्माभिः श्रोतव्यः। यदा देवेषु वेदेषु गोषु विप्रेषु साधुषु धर्मे मयि च विद्वेषः समा आशु विनश्यति। यस्य यदा देवेषु वेदेषु गोषु विप्रेषु साधुषु धर्मे मयि च विद्वेषः सवा आशु विनश्यति। एतत् सर्वमपि कृतवान् हिरण्यकशिपुः। अतः गोनाशः, विप्रनाशः, वेदाध्ययन क्रमना व्यवस्थानाशः, साधुनाशः, धर्मद्वेषः सर्वमपि कृतवान् हिरण्यकशिपुः। अतः तस्य मरणनिमित्तानि तेनैव विहितानि सन्ति। अवध्यः भवेयम् इति वरं स्वीकृतवान्। संहारस्य यानि निमित्तानि तानि सर्वाणि तेनैव विहितानि सन्ति। परन्तु निर्वैराय प्रशान्ताय सुसुताय महात्मने प्रह्लादाय यदा गृह्येत् अनिष्येपि वरोर्जितम्। प्रह्लादः इति कश्चन तनयः अस्य जायते। सः निर्वैरः प्रशान्तः महात्मा। तस्मै प्रह्लादाय यदा द्रोहं करोति दृह्यति तदा वरोर्जितमपि तम् अहम् हन्मि इति भगवान् ब्रवीति। अत्र प्रह्लादः जातः, तस्य शिक्षणव्यवस्थापि कृता। शुक्राचार्याः तस्य गुरुकुलस्य कुलपतयः ते अन्यत्र गताः। अतः तत्सुतो षण्णामर्कौ शिक्षकत्वेन नियोजितौ। ते तु प्रह्लादः राजकुमारः इति कृत्वा श्रद्धया उपदिदिशुः। उपदेशानन्तरं प्राप्तशिक्षणं प्रह्लादम् आहूय एतावत्पर्यन्तं किम् अधीतवान् इति ज्ञातुम् इच्छा सञ्जाता हिरण्यकशिपोः। प्रीत्या प्रह्लादम् आजुहाव। प्रह्लादम् अङ्कस्य उपरि उपवेश्य, वत्स प्रह्लाद, कथ्यताम् किम् एतावत्पर्यन्तं भवान् अधीतवान् इति। स तु ब्रवीति, अस्मिन् संसारे सर्वदापि उद्वेगः भवति। विषयाभिलाषेण सदा समुद्विग्नः संसारी जीवः न सुखमश्नाति। अतः सर्वमपि संसारं त्यक्त्वा भगवद्भक्तेषु कृतसङ्गः भगवन्तं भगवति शरणं गच्छेत् इति एतावत्पर्यन्तम् अहं ज्ञातवान् इति उक्तवान्। तदानीं एवं वचने सति हिरण्यकशिपोः कोपः अभवत्। किं मम सुतः मम पुरतः विष्णुभक्तिं प्रकटिष्यति। तदानीं शिक्षकौ अनिन्दयत्। पुनः ते शिक्षणं कृतवन्तः तस्य प्रह्लादस्य। तदानीं प्रह्लादं पुनः आहूय पुनः पप्रच्छ, एतावन्तं कालं यदशिक्षत् गुरोर्भवान् तद्वदतु इति। तदानीं प्रह्लादः ब्रवीति, श्रवणं कीर्तनं विष्णोः स्मरणं पादसेवनम् अर्चनं वन्दनं दास्यं सख्यमात्मनिवेदनम् इति पुंसार्पिता विष्णो भक्तिश्चेन्नवलक्षणः क्रियते भगवत्यद्धा तन्मन्ये अधीतमुत्तमम्। यस्य ग्रन्थस्य अध्ययने भगवती भक्तिः आविर्भवति तस्य ग्रन्थस्य अध्ययनम् उत्तमम् इति अहं भावयामि। भक्तिर्नाम माहात्म्य ज्ञानपूर्वकः निरन्तर प्रेम प्रवाहः भक्तिः इत्युच्यते। सा च भक्तिः सर्वेषु हृदयेषु वर्तते। कस्य कीदृशी भक्तिः अस्ति इति द्रष्टुं न शक्यते। परन्तु भक्तेः 9 चिह्नानि सन्ति। श्रवणं कीर्तनं विष्णोः स्मरणं पादसेवनम् अर्चनं वन्दनं दास्यं सख्यम् आत्मनिवेदनम्। भक्तेः 9 लक्षणानि ज्ञापकानि सन्ति। यः खलु श्रवणे अध्यात्मशास्त्रश्रवणे सक्तः स तु भगवती भक्तिमान् इति ज्ञायते।
यः खलु भगवन् नाम संकीर्तनं करोति तेन असौ भक्तिमान् इति ज्ञायते। भगवत् प्रतिमासु अर्चनं करोति कृपया सर्वे म्यूट कुर्वन्तु, कृपया सर्वे म्यूट कुर्वन्तु। भगवतः स्तुतिं करोति, भगवतः नमः, भगवते नमः, भगवते नमः करोति, भगवान् स्वामी अहं दासः इति चिन्तयति। भगवान् नाम न कश्चन भूतः नापि पिशाचः किन्तु अस्माकम् अत्यन्त समीपे वर्तमानः कश्चन सखा इति भावयति। एवं संसारे मोक्षे च भगवान् मम प्रेरकः नियामकः अस्ति इति चिन्तनं करोति। एतानि नवलक्षणानि भक्तेः। एतादृशी भक्तिः यस्य ग्रन्थस्य अध्ययनेन भवति तस्य ग्रन्थस्य अध्ययनम् अवश्यं कर्तव्यम् इति मम गुरोः शिक्षणम् इति प्रह्लादः उक्तवान्। एतत् श्रुत्वा हिरण्यकशिपुः अतीव कुप्यति। प्रह्लाद संहाराय आदेशं करोति, किङ्करान् आदिशति, प्रह्लादं संहरतु इति आदिशति। यः खलु हिरण्यकशिपुः स्वयं मरणहीनः भवेयम् इति वरं वौरे स एव हिरण्यकशिपुः प्रह्लादस्य मरणं इष्टवान्। प्रह्लादस्य मरणं सः इच्छति, परन्तु स्वस्य मरणं नेच्छति। एकदा गुरुकुले षण्डामर्गम् अपि नष्टः, केवलं छात्राः आसन्। तान् छात्रान् सर्वान् दृष्ट्वा प्रह्लादस्य हृदये दया आविर्बभूव। एते बालाः केवलम् उदरपोषणाय विद्यां ददति, एते गुरवः आत्मोद्धाराय अध्यात्मविद्यां नैव उपदिशति, अहमद्य उपदिशामि इति कृत्वा सर्वान् बालान् आहूय प्रह्लादः एव उपदिशति। प्रह्लादः वक्ति कौमार आचरेत् प्राज्ञः धर्मान् भागवतानिह दुर्लभं मानुषं जन्म तदपि अद्भुतम् अर्थदम्। प्रह्लादः ब्रवीति कुमार वयसि एव भागवतं धर्मम् आचरेत्। कुतः मम अस्माकं जन्मानि बहूनि भविष्यन्ति, परन्तु सर्वेष्वपि जन्मनि साधनं कर्तुं न शक्यते। केवलं मनुष्यजन्मनि एव साधनं कर्तुं शक्यते। तच्च मनुष्यजन्म दुर्लभं मानुषं जन्म। मानुषं जन्म दुर्लभं, यदि मानुषं जन्म लभ्यते तदपि अध्रुवं, नाम शाश्वतं न। तदेव मानुषं जन्म अर्थदं, पुरुषार्थप्रदं। पुरुषार्थसाधनं मानुषजन्म एव। तत् दुर्लभं, लब्धेपि न शाश्वतम्। अतः यदा वयं मनुष्याः भवेम, मनुष्यजन्म प्राप्नुमः, तदा कुमारवयस्येव धर्मान् भागवतान् आचरेत् इति उपदिशति। तत्र अस्माकं पृच्छा भवति, कुमारवयसा एव अध्यात्मश्रवणे वयं यदि सक्ताः भवेमः, अध्यात्मसाधने सक्ताः भवेमः, कथं जीवने सुखम् अनुभविष्यामः। सर्वेषामपि सुखस्य वाञ्छा अस्ति, परन्तु सर्वदापि दैवभक्तः एव यदि भवेयं तर्हि सुखी कदा भवेयम् इति पृच्छा अस्माकं हृदये उद्भवति। प्रह्लादः सयुक्तिकं ब्रवीति, वयं सर्वे दुःखं न इच्छामः, दुःखाय न प्रयतामहे, दुःखार्थं वयं प्रयत्नं न कुर्मः, दुःखं न अभिलषामः, परन्तु दुःखम् अनुभवामः। कथं? जन्मान्तरकर्मानुसारेण दुःखम् अनुभवामः। प्रारब्धकर्मानुसारम् अपेक्षा अभावेपि, तदर्थम् इति प्रयत्न अभावेपि दुःखम् अनुभवामः। तथैव प्रारब्धकर्मानुसारेण यस्मिन् वयसि यादृशं
सुखम अनुभवितव्यम् इति जन्मांतर कर्मानुसारेण व्यवस्था अस्ति तादृशं सुखम अनुभवाम एव। अतः चिंता मास्तु। यथा अनभिलाषेपि तदर्थमेव इति प्रयत्ने अकृतेपि दुःखं प्रारब्धकर्मानुसारेण अनुभवामः, तथैव प्रारब्धकर्मानुसारेण सुखमपि अनुभवामः। परन्तु केवलं विषयभोगसुखे एव प्रयत्नातिशयं मा कुरुत, भागवतान् धर्मान् आचरेत् इति प्रह्लादः उपदिशति। परन्तु प्रश्नान्तरम् अस्माकं हृदये जायते। वयं यदा अन्यस्मै जायसे नमस्कारं कुर्मः, ते खलु आशीर्वचनं कुर्वन्ति, शतायुर्भव इति। तथा शतायुः अस्ति अस्माकम्। इदानीं वयं बालाः, क्रीडालवः, यदि युवा भवेम तदा भोगम् अनुभवामः, यदा वृद्धाः भवेम तदा अस्त्येव अध्यात्मसाधनं। बाल्ये वयसि मोदम् अनुभवामः। कुतः? बाल्यं तत्र बाल्यसुखमपि वञ्चयित्वा यौवनसुखमपि वञ्चयित्वा केवलम् अध्यात्मसाधनं कुतः उपदिशति? अतः यदा वयं शतवर्षपर्यन्तं जीवामः, इदानीमेव कथम् अवसरः क्रियते इति। तदानीं प्रह्लादः ब्रवीति, वयं सर्वे अत्रैव मोहिताः वयं सर्वे शतायुषं पर्यन्तं वयं जीवामः इति। तत्र प्रह्लादेन निरूप्यते। पश्यन्तु बालाः, 50 वर्षाणि निद्रायामेव गतानि भविष्यन्ति। तत्र शतायुष्यवर्षे 50 वर्षाणि निद्रायामेव गतानि भवन्ति। तत्र 20 वर्षाणि बाल्ये गच्छन्ति। किमपि अज्ञात्वा एव क्रीडायामेव आसक्ताः, तदानीमेव 20 वर्षाः गच्छन्ति। अन्ते किं कर्तव्यमिति ज्ञानं भवति, कर्तुं शक्तिर्नास्ति इति वृद्धाप्ये 20 वर्षाः गताः। यौवने अन्धाः भवेम, सर्वमपि भोगम् अनुभवामः इति त्वरा भवति। कदा भगवतः स्मरणं जायते? 50 वर्षाः निद्रायां गताः, 20 वर्षाः बाल्ये गताः, अशक्तो 20 वर्षाः वृद्धाप्ये गताः, मध्ये यौवनेन मदान्धाः भवामः। कदा धर्माचरणस्य अवकाशः भवति? अतः कौमार आचरेत् प्राज्ञः धर्मान् भागवतान् इति ब्रवीति। अनन्तरं भगवतः सेवां, भगवती भक्तिः कर्तव्या। परन्तु भगवान् कुत्र अस्ति? सः हेड आफीस् मध्ये अस्ति। वयम् अत्र कल्याणनगरे उपविश्य कृष्ण हरे कृष्ण इति वदामश्चेत् कथं तस्य श्रोतारं गच्छति? कथं गच्छेत् श्रोत्रम् इति प्रश्नः उद्भवति। अतः प्रह्लादः वक्ति, न हि अच्युतं प्रीणयतः बह्वायासः असुरात्मजाः। अच्युतं प्रीणयतः बह्वायासः न। कुतः? आत्मत्वात् सर्वभूतानां सिद्धत्वादिह सर्वतः। भगवान् नाम कश्चन सर्वकारीय अधिकारी न, कस्मिंश्चित् कोष्ठे उपविष्टुम्। अयं भगवान् सर्वत्र सर्वजीवेषु अन्तर्यामी अस्माकं पुरतः एव तिष्ठति। आत्मत्वात् सर्वभूतानां सर्वजीवानामपि अन्तर्यामितया अस्माकं पूजां स्वीकर्तुं सिद्धः एव सर्वत्र प्राणिषु जीवेषु। अतः न हि तत्र अच्युतं प्रीणयतः बह्वायासः। अतः एव तत्र कञ्चन विशेषांशं ब्रवीति, तस्मात् सर्वेषु भूतेषु दयां कुरुत सौहृदं भावम् आसुरम् उन्मुच्य तया तुष्यति अधोक्षितः।
भगवत्पूजा नाम न केवलं शालिग्रामादि प्रतिमासु एव षोडशोपचार पूजा, परन्तु सर्वजीवेष्वपि भगवान् अस्ति इति भावनया सर्वत्रापि प्रीतिं कुर्यात्, सर्वत्रापि उपकारं कुर्यात्, तदेव भगवतः श्रेष्ठं पूजनम्। भवन्तः असुरबालकाः, भवद्भिः कर्तव्या देवपूजा कीदृशी चेत् सर्वेषु भूतेषु दयां कुर्त सौहृदम्, सर्वेषु अपि जीवेषु दयां कुर्त, तदेव ईश्वरपूजनम् इति विशेषतः भगवान् प्रह्लादः उपदिशति। इदानीं वयं सर्वे अस्मासु केचन भगवद्भक्ताः सन्ति, परन्तु ते भगवती केवलं प्रतिमास्वेव भगवतः आराधकाः भविष्यन्ति। केचन भक्ताः भवन्ति केवलं समाजसेवां कुर्वन्ति, भगवतः विस्मरणे रताः। अतः किञ्चिदुपरि कुर्वन्तु। एवं सम्यक् अस्ति। न केवलं प्रतिमासु नापि केवलं तत्र न केवलं जीवेषु सर्वेष्वपि भगवान् आस्ते, प्रतिमास्वपि भगवान् आस्ते। अतः उभयत्रापि भगवतः पूजा कर्तव्या। न दृश्यते वा? इदानीं दृश्यते वा? नैव इदानीं दृश्यते। तत्र स्थातुं इदानीं सम्यक् अस्ति। कथयन्तु। तस्मात् सर्वेषु भूतेषु दयां कुरुत सौहृदम्, आसुरं भावम् उन्मुच्य दया तुष्यति अधोक्षितः। अतः भगवान् कदा तुष्यति? सर्वेषु जीवेषु भगवान् आस्ते इति कृत्वा, सर्वत्रापि दयां सौहृदं कृत्वा सर्वेभ्यः अपि उपकारं कुर्यात्, तदेव भगवतः ईश्वरपूजनम् इति प्रह्लादः उपदिशति। तत्र षण्डामर्कौ आगतौ गुरुकुलं निःशब्दमस्ति, कथं छात्राः न सन्ति वा इति पश्यन्ति। छात्राः स्वस्व आसनेषु समासीनाः, ते सर्वेपि तन्मयतया प्रह्लाद उपदेशश्रवणे रताः। एतत् दृष्ट्वा यदि किञ्चित् विलम्बं कुर्मः, एतत् सर्वं स्पेशल क्लास अरेंजमेंट्स अस्माभिः एव कृतः इति हिरण्यकशिपुः भावयति। इदानीमेव तत्र गत्वा वदामः इति शीघ्रं हिरण्यकशिपोः समीपे गच्छति। तत्र वदन्ति, अस्माकं मम पुत्रं कः, मम पुत्रस्य मतिः केन विदूषिता इति भवान् पृच्छति। भवतः सुतः प्रह्लादः एव गुरुकुलं दूषयति। गुरुकुले सर्वानपि छात्रान् विमार्गस्थान् करोति इति तत्र गत्वा अब्रुवन्। तदानीं हिरण्यकशिपोः कोपातिशयः सञ्जातः। प्रह्लादम् आकारयामास। प्रह्लादः आगतः, सः सविनयं कृताञ्जलिः नमस्चकार। परन्तु तस्य प्रह्लादस्य विनयः अतिशयकोपजनकः अभवत्। हिरण्यकशिपोः स वदति, हे दुर्विनीत मन्दात्मन् कुलभेदकर अधम स्तब्धं मच्छासुनोद्वृत्तं नेष्ये त्वाद्ययमक्षयम्। मम शासनम् अतिक्रम्य वर्तसे, त्वां यमक्षयं नेष्ये अद्य। सः ब्रवीति, क्रुद्धस्य यस्य कंपन्ते त्रयो लोकाः सहेश्वराः तस्य मे अभिहितं मूढ शासनं किं फलोत्यगाः। अहं यदा क्रुद्धः भवामि, सहेश्वराः त्रयः लोकाः कंपन्ते, परन्तु भवान् मम सुतः बालः मम शासनम् अतिक्रामति किल। कस्य बलेन एवं प्रवृत्तिः तव इति पृच्छति। तदानीं प्रह्लादः वदति,
न केवलं मे भवतश्च राजन् सवै बलं बलिनाञ्चापरेषाम्। ताता न केवलं मम बलं भगवतः मम पुरतः आर्भटं कुर्वन् अस्ति किल भवान्, तवापि तस्यैव बलं, सर्वेषामपि भगवतः एव बलं, तेन प्रदत्तेन बलेन एव वयं सर्वे बलिनः। एवम् उक्त्वा अन्यमपि वदति, अन्यदपि वदति प्रह्लादः, अहं 10 दिशः जेष्यामि इति भवान् वदति, तव शत्रवः 10 दिक्षु न सन्ति, तव अन्तः एव सन्ति, केवलं 6 शत्रवः, तान् कामक्रोधादीन् 6 शत्रून् अन्तर्हितान् अविजित्य दिशो 10 दिशः विजिताः इति भावयति भवान्, सर्वं मूर्खं सर्वमपि मौर्ख्यम् इति सः आक्षिपति। तदा हिरण्यकशिपुः तत्र चिन्तनं करोति, एवं यदि शृण्वन्नेव भवेयम्, अहमपि तत्र प्रह्लादस्य शिष्यः भवेयं वा इति भीतिः भवति। तदा हिरण्यकशिपुः प्रह्लादस्य वचनानि श्रुत्वा कोपेन ब्रवीति, यत्तं त्वं मर्तुकामोऽसि यः अतिमात्रं विकत्थसे, विनाशकाले विपरीतबुद्धिः इति गाथां शृणुमः वयं। तथा व्यक्तं त्वं मर्तुकामः असि, मरणे इच्छा प्रबला इति भवतः मन्ये, कुतः अतिमात्रं विकत्थसे मम पुरतः। सोऽहं विकत्थमानस्य शिरः कायात् हरामि ते, गोपायेत हरिस्वाद्य यस्ते शरणमीक्षितः। यः भवतः रक्षकः इति भवान् श्रद्धदाति, सः भगवान् अस्ति चेत् रक्षतु, अहं तव शिरः हरामि इति क्रोधेन हिरण्यकशिपुः ब्रवीति। तदानीं प्रह्लादः न बिभेति, कुतः रक्षणं संहारः भगवदधीनः न मनुष्याधीनः। अयमेव हिरण्यकशिपुः पूर्वं हिरण्याक्षसंहारसन्दर्भे हिरण्याक्षः मृतवान्, तस्य परिवाराः शोके संतप्ताः शोकमग्नाः। तदानीं हिरण्यकशिपुः ब्रवीति, कुतः शोकं कुर्वन्ति, आत्मा तु नित्यः, आत्मा न म्रियते, देहस्तु न जीवति, कुतः भवतां शोकः। यदि यावत्पर्यन्तं भगवान् इमं रक्षामि इति संकल्पं करोति, तावत्पर्यन्तं सर्वे सुखिनः भवन्तु, यो हि गर्भे इति वदति हिरण्यकशिपुः। स एव हिरण्यकशिपुः प्रह्लादस्य संहाराय बहुवारं प्रयत्नं कृत्वा तत्र विफलो जातः। प्रह्लादं भगवान् रक्षति इति मतिः न प्रादुर्भूता। अहं तव शिरः हरामि, गोपायेत हरिः इति आक्षेपं कृत्वा खड्गपाणिः पुरः आगच्छति। यं भगवन्तं भवान् स्तौति नित्यशः, यस्मिन् भगवती तव श्रद्धा अस्ति, स कुत्र अस्ति भगवान् इति पृच्छति। तदानीं प्रह्लादः वदति, सः भगवान् मयि अस्ति, त्वयि अपि अस्ति, सर्वत्र आस्ते, सः वासुदेवः, सर्वत्र वसति सः, इदं सर्वम् ईशावास्यम् इति प्रह्लादः ब्रवीति। अस्मिन् स्तम्भे वर्तते वा इति पृच्छति हिरण्यकशिपुः। सर्वत्रापि वर्तते, यः भगवन्तं भगवती श्रद्धावान् तस्य स्तम्भेपि भगवान् दृश्यते, अन्यत्रापि भगवान् तस्य भगवतः दर्शनं भवति। यस्य खलु भगवती श्रद्धा नास्ति, तस्य गर्भगृहेपि भगवतो दर्शनं न भवेत्। तदानीं सः खड्गं प्रगृह्य उत्पतितः वरासनात् स्तम्भं बभञ्ज अतिबलः स्वमुष्टिना, स्वमुष्टिना सभास्तम्भं बभञ्ज। तदानीं तस्य स्तम्भतः
अपूर्व प्रकाशः प्रादुर्भूतः। तस्य प्रकाशस्य पुरतः चक्षुषः उद्घाटनमेव अशक्यः यथा भवेत् तावान् प्रकाशः प्रादुर्भूतः। तावती प्रकाशे नरसिंहः प्रकटितः। सत्यं विधातुं निजभृत्य भाषितं व्याप्तिं च भूतेषु अखिलेषु चात्मनः अदृश्यत अद्भुतरूपमुद्वहन् स्तंभे सभायां न मृगं न मानुषम्। तस्मिन् स्तंभे नरसिंहः प्रादुर्बभूव। कुतः प्रादुर्बभूव? सत्यं विधातुं निजभृत्य भाषितं। निजभृत्यः प्रह्लादः भगवान् सर्वत्र अस्ति इति भाषते। अतः प्रह्लादस्य वचनं सत्यं कर्तुम् अहं सर्वत्र अस्मि इति जगतः प्रदर्शयितुं सभास्तम्भे भगवान् प्रादुर्बभूव। तदानीं हिरण्यकशिपुः चिन्तयति, अहं मृगेण मम मृगेण संहारः मास्तु नरेण संहारः मास्तु इति वरं लब्धवान्। परन्तु अयम् अद्भुतः नरमृगः नरसिंहः एतादृशः अपि नरत्वसिंहत्वयोः समावेशः यत्र अस्ति तादृशः कश्चन भूतः अस्ति इति यदि भावयामि तर्हि तस्मादपि मरणं भवतु मा भवतु इति परम् अहं पृच्छं। परन्तु तादृशः कश्चन भूतः अस्ति इत्येव मया न ज्ञातः इति आश्चर्यचकितो भवति। भगवान् किञ्चित् कालपर्यन्तं हिरण्यकशिपुना साकं युद्धविनोदं करोति। हिरण्यकशिपुः यं यं वरं लब्धवान् तस्य कस्यापि वरस्य उल्लङ्घनम् अकृत्वा हिरण्यकशिपोः संहारः कर्तव्यः इति भगवतः चिन्ता। अतः हिरण्यकशिपुना साकं किञ्चित् कालपर्यन्तं युद्धविनोदं कृत्वा यदा सन्ध्या आगता, सायं सन्ध्यायां द्वारस्य मध्ये उपविष्टः सन् नरसिंहः हिरण्यकशिपुं स्व अंके निवेश्य केवलं स्वनखैः तस्य उरः विददार, आन्त्रमालं दधार, जहार प्राणम्। तदानीम् अहं दिवा अवध्यः भवेयं, रात्रौ अवध्यः भवेयम् इति हिरण्यकशिपुः पृष्टवान् वरम्। अतः दिवापि मास्तु रात्रौ अपि मास्तु, सन्ध्यायाम् अहं संहरामि इति सङ्कल्पितवान्। अनन्तरम् उपरि मम मरणं मा भूत्, अधः मरणं मा भूत् इति पृष्टवान्। अतः उपरि आकाशेपि मास्तु भूम्यामपि मास्तु इति कृत्वा अंके एव तस्य हिरण्यकशिपुं निवेश्य तत्रैव हृदयं विददार। न केनापि आयुधेन मम मरणं भवतु इति पृष्टवान् सः। अतः केवलं नखैः एव तस्य मरणं सः तस्य उदरविदारणं कृतवान् नरसिंहः। तदानीं तत्र कश्चन हरिदासः स्वगाने वदति, हिरण्यकशिपुं नरसिंहः संहृतवान् इति सर्वत्रापि वदन्ति, नैव संहृतवान्। परन्तु प्रह्लादं दृष्ट्वा एतादृशाः प्रह्लादाः कति सन्ति अस्य उदरे इति द्रष्टुम् उदरविदारणं कृतम् इति वर्णयन्ति। तत्र अस्य वर्णनस्य किं मूलम् चेत् अनेकदैत्यसंहारः भगवता कृतः, परन्तु अत्र मम प्रह्लादस्य पितुः सम्बन्धः सङ्गतिः ममापि अस्ति इति आन्त्रमालां धरति। अतः अयं न संहृतवान्, किन्तु प्रह्लादाः ईदृशाः कति सन्ति अस्य उदरे इति द्रष्टुमिव हृदयं विददार इति हरिदासः कन्नडभाषायां वर्णयन्ति। तदानीम् आकाशतः पुष्पवृष्टिः अभवत्, देवानां गानम् अभवत्, अप्सरसां नृत्यम् अभवत्। सर्वेपि नरसिंहम् अस्तुवन्, ब्रह्मादयोपि अस्तुवन्। तथापि नरसिंहः मुखे प्रसन्नतां न ददर्श। तदानीं प्रसन्नः नरसिंहः यदा न अभविष्यत् तदानीं
ब्रह्मा वदति श्रियं लक्ष्मीं मातः भवान् गत्वा भवती गत्वा स्तोत्रं करोतु इति। सा वदति एतादृशं भीकरं क्रुद्धं मम भर्तारम् एतावत्पर्यन्तं कश्चन न दृष्टवान् नाहम् अस्य पुरतः तिष्ठामि इति। अनन्तरं प्रह्लादमाहूय ब्रह्मा ब्रवीति वत्सा प्रह्लाद भवान् स्तोत्रं करोतु इति। प्रह्लादः नरसिंहस्य पादौ स्पृष्ट्वा भक्त्या कंपितगात्रः कृताञ्जलिः सन् पुरः तिष्ठति। तदा नरसिंहः प्रसन्नः जातः। प्रह्लादस्य शिरसि स्वस्य अमृतकर हस्तं स्थापितवान्। तस्य अशुभं सर्वं विनष्टमभूत्। तदानीं प्रह्लादः स्तोत्रम् उपचक्रमे। भगवान् अनन्तगुणपरिपूर्णः। ब्रह्मादयः सर्वेपि रमा ब्रह्मादयः सर्वेपि वेदाभिमानि देवताः सर्वेपि संगत्य भवतः एकस्य गुणस्यापि अन्तं ज्ञातुं न समर्थाः। एवं सति अहं कश्चन बालः कथम् अहं स्तोतुं शक्नोमि? अहं स्तोत्रं करोमि इति न विशेषः, मम स्तोत्रं श्रोतुं भवान् अत्र उपविष्टः इत्येव विशेषः। अद्य मम अयं निर्णयो जातः। भगवान् केवलया भक्त्या परितुष्यति, न धनेन न पाण्डित्येन, भक्तिहीन पाण्डित्येन भक्तिहीन दानादिना तपसा च भगवान् न परितुष्यति, केवलं भक्त्या परितुष्यति। भवान् पूर्णकामः, तथापि अस्माकं पूजां स्वीकरोषि। कुतः? अस्मासु दयां कृत्वा अस्माकम् उद्धाराय अस्माकं पूजां स्वीकरोति भवान्, न तु त्वदर्थे। यथा दर्पणे प्रतिबिम्बः सुन्दरः भवेत् इति कृत्वा बिम्बम् अलङ्कारयामः, तत्परित्यज्य दर्पणं यदि अलङ्करिष्यामः न प्रतिबिम्बे सौन्दर्यं भवति। दर्पण अलङ्कारकरणेन सौन्दर्यं प्रतिबिम्बेन भवति, बिम्बस्य अलङ्कारेण सौन्दर्यं प्रतिबिम्बे भवति। एवं भवान् बिम्बः, अहं प्रतिबिम्बः। अतः प्रतिबिम्बभूतेषु अस्मासु यद्यत् सौन्दर्यं भवेत् तदा बिम्बे भगवती अलङ्कारः कर्तव्यः। अतः भगवतः पूजा कुतः कर्तव्या? भगवतः क्षुत्पिपासादि न भवति, तस्य कस्यापि आवश्यकता नास्ति, सः स्वयं परिपूर्णः। तथापि भगवतः षोडशोपचार पूजां कुर्मः। कुतः चेत् भगवते आवश्यकमस्ति इति न, प्रतिबिम्बभूतेषु अस्मासु षोडशोपचारः आवश्यकः। अतः बिम्बभूता भगवतः षोडशोपचार पूजां समर्पयामः इति प्रह्लादः ब्रवीति। अन्ते प्रह्लादाय वरं याचितुम् अवकाशः ददाति नरसिंहः। भवान् वरं वृणोतु इति। नरसिंहस्य पुरतः प्रह्लादो ब्रवीति, यः किञ्चित् मूल्यं दत्वा किञ्चित् धान्यादिकं क्रीणाति सः वणिक् व्यापारकर्ता। अहं भक्तः, निष्कामभक्तः, अतः भवतः सकाशात् कमपि वरं न वृणोमि। यः भक्तेन किमपि न वाञ्छति सः स्वामी भवति, स्वामिना यत्किमपि न वाञ्छति यः सः भक्तो भवति। अतः अहं निष्कामभक्तः, भवानपि निष्कामस्वामी, अतः मम कश्चनोपि वरः मास्तु इति प्रह्लादः ब्रवीति। तदानीं नरसिंहः अवश्यं त्वया वरः वरणीयः एव इति आग्रहः क्रियते। तदानीं प्रह्लादः वदति, यदि भवान् वरः वरणीयः इति आग्रहं करोति, भगवान् देवः तव आज्ञां शिरसा अहं धृत्वा कञ्चन वरं वृणे। किमिति? भवन्तं सर्वोत्तमं विलोक्य
भवतः पुरतः कञ्चन वरं वृणोमि इति भावना एव मम मनसि मास्तु इत्येकं वरं वृणोमि इति उक्तवान्। भवतः भगवती अदृष्टेपि वयं पट्टिकां रचयामः किं किम् अस्माकम् आवश्यकमिति, परन्तु नरसिंहः पुरतः एव वर्तते, यत्किमपि पृष्ठं ददाति, परन्तु प्रह्लादः तस्मिन् सर्वोत्तमे भगवती सुप्रसन्ने श्रीनिकेतने प्रह्लादः वदति न कमपि वरम् अहं वरयामि, न कमपि वरं वृणोमि भवतः सकाशात्, वर प्रार्थना बुद्धिरेव मम मा भूतिति एकं वरं वृणोमि इति ब्रवीति। अनन्तरं मम द्वेषकर्तुः पितुः नरकादनर्थः मा भूत् इति अपरं वरं वृणोति। प्रह्लादस्य एवं सात्विकतां दृष्ट्वा नरसिंहः प्रीणाति। नरसिंहः तस्य ऐहिकभोगं पारत्रिकभोगं च ददाति, अनुग्रहं करोति। अनेकेपि विषयाः सप्तमस्कन्धे अन्त्यभागे भवन्ति, वर्णाश्रमधर्मनिरूपणम् इत्यादिकं भवति। तत्सर्वं वर्णयितुम् अत्र अवकाशो नास्ति। अन्यः अपि उपन्यासकः मम अनन्तरं उपन्यासं कर्तुं सिद्धः वर्तते। अतः नरसिंहस्य प्रह्लादे नरसिंहस्य अनुग्रहातिशय वर्णने अहं विरमामि। एतावन्तं कालं नरसिंहस्य हिरण्यकशिपु इदं चरितं हिरण्यकशिपोः द्वेषस्य चरितं, प्रह्लादस्य भक्तेः चरितं, नरसिंहस्य महिमा वर्णनचरितम्, एतत् सर्वमपि हृदये वयं कृत्वा अल्पे बाल्ये वयसि एव धर्माचरणे प्रवृत्तिः कर्तव्या इति प्रह्लादस्य उपदेशः। भगवतः समीपे कञ्चिदपि वरम् अवृणीय तत् केवलं भगवतः अनुग्रहमेव प्रार्थयामः इति प्रह्लादस्य प्रवृत्त्या वयं जानीमः इति उक्त्वा अस्माकं निरूपणभाषासु कश्चन दोषः भवेयुः, केचन दोषाः भवेयुः, सर्वेपि तान् दोषान् विस्मृत्य भागवते श्रद्धया प्रीत्या श्रुतवन्तः सर्वेभ्योऽपि भूयांसि मांसि। कृष्णार्पणमस्तु। प्रोफेसर श्री रामविठलाचार्य महोदयाय अनन्तान् धन्यवादान् अहं वितरामि। यतः यङ्कमपि वयं पृच्छामः तदा वा भवान् धर्मानुष्ठानं करोति इति पृच्छामः। पृष्टः सः वदति, भोः इदानीं किमर्थं, यदा अहं विश्रान्तः भवामि, यदा अहं 60-वर्षीयः भवामि, तदा अहं धार्मिक आचरणानाम् अनुष्ठानं करोमि, तावत्पर्यन्तं मास्तु, कृपया उपदिशतु, मा उपदिशतु इति सः अञ्जलिबन्धं करोति। किन्तु प्रह्लादस्य उपदेशः सर्वान् प्रति एवमस्ति, कौमार आचरेत् प्राज्ञः धर्मान् भागवतानिह। वार्धके वयसि धर्मानुष्ठानं न कर्तव्यं, बाल्ये वयसि आरब्धव्यं। यदस्माभिः बाल्ये वयसि आरभ्यते तत्सर्वं मरणपर्यन्तं तिष्ठति। यत् मरणकाले अभ्यस्यते तदा एव विस्मर्यते। अतः आमरणं तत् स्मृतिपथे न तिष्ठति इति कारणेन प्रह्लादः सर्वान् अपि उपदिशति, कौमार आचरेत् प्राज्ञः धर्मान् इति। एवं नवविधायाः भक्तेः वर्णनं कृतं रामविठलाचार्य महोदयेन। अपि च भगवतः सर्वत्र व्याप्तिरस्ति। न एकस्मिंश्चित् पदे सः भगवान् न उपविष्टवान्, किन्तु सर्वत्र सः व्याप्तः अस्ति। सः अस्माकं समेषां कर्मणां द्रष्टा अस्ति इति कारणेन उपनिषत्सु सर्वसाक्षी इत्युच्यते, सर्वव्यापी इत्यप्युच्यते इत्यादयः अनेके अद्भुताः विषयाः सप्तमस्कन्धस्थाः
प्रोफेसर रामविठलाचार्य महोदयेन अत्र निरूपिताः। वयं सर्वेपि अद्य ये श्रोतारः स्मः सर्वेपि नितरां धन्यतमाः इति अहं भावयामि। यत् एतादृशाणां भागवतोत्तमानां मुखात् भागवतस्य नरसिंहस्य प्रह्लादस्य कथा श्रवणं तदस्माकं महते भागधेयाय कल्पते इति अहं पूर्वमेव उक्तवान्। तत्तादृशाय विद्वत्तल्लजाय पुनः अहं चरणनयनयोः सभक्तिश्रद्धं साष्टाङ्गपातं प्रणिपत्य उभाभ्यामपि संस्थाभ्यां भूरिशः भूरिशः अनन्तान् धन्यवादान् वितरामि। आचार्य नमो नमः। पुनः अहम् इदानीम् अग्रे सरामि। अग्रे व्याख्यातारः भवन्ति महामहोपाध्यायाः साधुभद्रेशदास श्रीमच्चरणाः। ये च पुरुषोत्तम दर्शनम् इति लोके यत् प्रथितं दर्शनमस्ति तद् दर्शनम् अनुसृत्य बादरायणकृतानां ब्रह्मसूत्राणां व्याख्यातारः सन्ति इति अस्माकं समेषां नितरां मोदावहः अयं विषयः। यतः भाष्यकाराः अवसन् भाष्यकाराः तस्मिन् काले अवर्तन्त इत्येव शृणुमः, किन्तु अद्य अस्माकं कालेपि तत्तादृशाः भाष्यकाराः निवसन्ति चेत् किं वा अस्य जन्मनः अपरम् आवश्यकम् अस्ति। अतः तत्तादृशान् साधु भद्रेशदास श्रीमच्चरणान् अहम् अनुरुन्धे। ये च स्वामिपादाः पूर्वमीमांसायां न्यायवैशेषिकयोः साङ्ख्ययोगे च नितरां कृतभूरिपरिश्रमाः। एतैः महोदयैः वेदान्तभास्करः दर्शनशास्त्रसार्वभौमः आचार्यप्रवरः विद्वत्सार्वभौमः अभिनवभाष्यकारः वेदान्तमार्तण्डः दर्शनकेसरी महामहोपाध्यायः इति अनेके पुरस्काराः देश विदेशयोः अनेकाभिः संस्थाभिः प्रदत्ताः एतैः स्वायत्तीकृताः। अपि च अनेके ग्रन्थविशेषाः प्रबन्धाश्च एतैः महानुभावैः विरचिताः प्रकाशिताश्च। नैकासु संस्थासु अध्यापनकर्मणि निरताः। तान् सर्वान् अहम् अत्र संगृह्य वदामि चेदपि एकघण्टा तत्रैव अपगच्छति इति कारणेन अत्रैव अहं विरम्य साधु भद्रेशदास स्वामी पादानां श्रीचरणयोः सभक्तिश्रद्धं साष्टाङ्गपातं प्रणिपत्य स्वागतीकृत्य प्रसन्नवचनेन तान् अनुरुन्धे। श्रीमद्भागवत उपाख्यानानां स्वामिनारायण वचामृते उल्लेखः इत्यस्मिन् विषये स्ववाग्व्यापारेण अस्मान् सर्वान् तोषयन्तु भवन्तः। ओम शन्नो मित्रशं वरुणः शन्नो भवत्वर्यमा शन्न इंद्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ओम शांति शांति शांतिः। ओम स्वामी नारायणः साक्षादक्षर पुरुषोत्तमः
सर्वेभ्यः परमां शान्तिम् आनन्दं सुखमर्पयेत्। श्रीचरणाः न दृश्यन्ते, दर्शनभाग्यं कल्पयन्तु कृपया। इतः तु तदुद्घाटितमेव वर्तते। एवं तथापि तत्र भवन्तः पश्यन्तु। हाँ हाँ न दृश्यन्ते। दृश्यन्ते वा? न दृश्यन्ते। इतः तु उद्घाटितमेव वर्तते। श्रीचरणः अत्र तु सर्वं सिद्धमस्ति, किन्तु एकवारं पुनः कृपया पश्यन्तु। एवं एवं पश्यामि। हरि ओम हरि ओम। कृपया अनम्यूट कृत्वा म्यूट कुर्वन्तु। म्यूट अनम्यूट कुर्वन्तु। एकवारं अनम्यूट लॉगआउट कृत्वा पुनः लॉगिन कुर्यात्। प्रायः तदेव कुर्वन्ति ते। इदानीं न दृश्यन्ते अत्र। इदानीं दृश्यन्ते स्वामिपाद। एवं ओम स्वामिनारायणः साक्षादक्षर पुरुषोत्तमः सर्वेभ्यः परमां शान्तिम् आनन्दं सुखमर्पयेत्। सर्वेभ्यो नमो नमः। अयमतीव आनन्दस्य विषयः यत् श्रीमद्भागवतम् अनुसृत्य इदानीं विचाराः प्रचलन्ति। इदं तु महापुराणं वैदिकं शास्त्रमस्ति। श्रीमद्भागवते एव अस्य महिमा सुवर्णितः वर्तते। निगमकल्पतरोर्गलितं फलं शुकमुखाद् अमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुः अहो रसिका भुवि भावुकाः। यथा श्रीमद्भगवद्गीतायाः विषये उक्तमस्ति, सर्वोपनिषदो गावो दुग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत् इति। सर्वोपनिषदो गावो दुग्धा गोपालनन्दनः। तथैव अत्रापि निगमकल्पतरोर्गलितं फलम् इदं श्रीमद्भागवतम् अस्ति। स्वामिनारायण संप्रदाये अस्य ग्रन्थस्य अतीव महात्म्यं वर्तते। तत्रापि भगवता व्यासेन इदम् उक्तमस्ति, प्रणीतं वर्तते। अतः भगवत् व्यासोक्तत्वात् प्रमाणमिदम् इति संप्रदाये अतीव महत्वं भजते। अन्यच्च भगवता स्वामिनारायणेन उक्तमस्ति यत् इदं भागवतं समग्रस्य वेदस्य पुराणानाम् इतिहासस्य पंचरात्रशास्त्रस्य योगशास्त्रस्य सांख्यशास्त्रस्य सारभूतम् इति तेषां वचनमस्ति।
वचनामृतम् इति ग्रन्थः स्वामिनारायण संप्रदाये अतीव वैशिष्ट्यं भजते, परम प्रमाणतया अंगीक्रियते। तत्र उपदेशाः सन्ति भगवतः संगृहीताः। तत्र यत् प्रधान प्रतिपाद्य विषयः वर्तते वचनामृत शास्त्रे, मोक्षाय मुक्तये प्रधान प्रतिपाद्य विषयः इत्युक्ते यथा अद्वैत ग्रंथेषु अद्वैतं प्रधान प्रतिपाद्य विषयतया भवति, विशिष्टाद्वैत ग्रंथेषु विशिष्टाद्वैत दर्शनं प्रधान प्रतिपाद्य विषयतया भवति, द्वैत ग्रंथेषु द्वैत दर्शनं प्रधान प्रतिपाद्य विषयतया भवति। सर्वेपि वैदिकाः संप्रदायाः, तथापि तत्र आचार पद्धतिः, साधना पद्धतिः, मोक्षस्य व्याख्यानम् इत्यादि दृष्ट्या तत्र तत्र संप्रदायानां भेदः भवति। वैदिकत्वेन सर्वेपि संप्रदायाः समानाः, समानतयैव समादृताः। तथैव अत्रापि वचनामृते अक्षर पुरुषोत्तम दर्शनस्य प्रतिपादनम् अस्ति। वैदिक शास्त्राणि एव प्रामाणिकतया संगृह्य अस्य अक्षर पुरुषोत्तम दर्शनस्य प्रतिपादनं कृतं वर्तते वचनामृते। तस्मिन् वचनामृते तत्र तत्र भागवत प्रोक्त आख्यानानां, न केवलम् आख्यानानां किन्तु इतरेपि ये विषयाः सन्ति तेषाम् उल्लेखाः अत्र प्राप्यन्ते। तदधिकृत्य अत्र किञ्चित् वक्तुम् अहम् आदिष्टः। प्रप्रथमतः अयं ग्रन्थराजः श्रीमद्भागवतम् इति ग्रन्थराजः, पुराणराजः, महापुराणं, तस्य उत्पत्ति विषये अद्भुता कथा भागवते एव वर्णिता। सा कथा स्वामिनारायण संप्रदायेपि स्मर्यते। अत्रैव उक्तमस्ति, अस्य शास्त्रस्य यथा भगवद्गीतायाः मूलं तत्र अर्जुनस्य विषादः भवति। प्रथम एव अध्यायः भगवद्गीतायाः अर्जुन विषाद योगः इति। अर्जुन विषाद व्याजेन भगवद्गीतायाः प्राप्तिः संजाता। एवमेव वाल्मीकि शोक व्याजेन रामायणस्य प्राप्तिः जाता। शोकः श्लोकत्वम् आगतः इति उच्यते रामायण विषये। तथैव छान्दोग्य उपनिषदि यः सप्तमः अध्यायः यत्र भूमविद्यायाः वर्णनमस्ति, तत्र नारद महर्षेः शोकः वर्तते। सनत्कुमारं प्रति सः वदति, सोऽहं भगवो शोचामि, तं मां शोकस्य पारं तारयतु इति। मया श्रुतमस्ति यत् भवादृशः ये सन्ति ते शोकस्य पारं तारयति इत्यादि। तदनन्तरं भूमविद्यायाः प्राप्तिः जाता। एवं तत्र तत्र अस्माकं भारतवर्षे महापुरुषाणां शोकः, एतेन श्लोकेन ग्रन्थानां शास्त्राणाम् उत्पत्तिः जाता। तथैव भागवत विषये उक्तमस्ति, प्रथमस्कन्धे एव आरम्भे एव सा कथा आगच्छति। यद्यपि भगवान् व्यासः तस्य कदापि शोकः न भवति, तस्य कदापि दुःखमपि न भवति, किन्तु शोकव्याजेन, दुःखव्याजेन, तत्र लीलामात्रेण अस्माकं शिक्षणाय तत्र तैः शोकः स्वीकृतः। तेषां मनसि विचाराः प्रचलन्ति। सरस्वती नद्याः तटे गत्वा एकान्ते विचारं कुर्वन्ति। मया बहु कार्याणि कृतानि, वेदस्य विभागः कृतः। कृपया सर्वे म्यूट भवन्तु।
वारं वारं वदामि अहं, बहु विघ्नः जायते। तैः विचारः कृतः, मया वेदस्य विभागः कृतः, मया महाभारतमपि रचितं, येन सर्वेषामपि ज्ञानं सुलभं भवेत्, तथापि नाति प्रसीदत् हृदयः, तस्य हृदयं प्रसन्नतायुक्तं न जातम्, अतः सरस्वत्यास्तटे सः गच्छति। अंतःकरणे सर्वं तत्र यद्यत् कृतं पुनः पुनः स्मरति, तथापि तत्र सन्तोषः न भवति। तेषामेव वचनं व्यासपादानां, तथापि बत मे देह्यो ह्यात्मा चैवात्मना विभुः, असंपन्न इव आभाति ब्रह्मवर्चस्य सत्तमः। नारदंपदी इदं वचनमस्ति। असंपन्न इव आभाति, आत्मा न संतुष्यति। तदा नारदः वदति, यद्यपि भवद्भिः बहु कार्याणि कृतानि, सम्यक् उपकारभूतमेव वर्तते, तथापि भवता अनुदितप्रायं यशो भगवतो मलं, येनैवासो न तुष्येत मन्ये तद्दर्शनमखिलम्, यथा धर्मादयश्चार्था मुनिवर्यानुकीर्तिताः, न तथा वासुदेवस्य महिमा ह्यनुवर्णितः। धर्म विषये वा अर्थ विषये वा काम विषये वा सर्वत्र भवद्भिः सम्यक् उक्तं, तथापि न तथा वासुदेवस्य महिमा ह्यनुवर्णितः। वासुदेवस्य भगवतः श्रीकृष्णस्य न तथा महिमा वर्णितः। एवं यदा महर्षिः नारदः वदति, तदनन्तरं भगवता व्यासेन श्रीमद्भागवतस्य प्रणयनं कृतम्। अत्र एवं तात्पर्यं प्रदर्श्यते यत् वाल्मीकि समये भगवान् रामः प्रत्यक्षः आसीत्। प्रत्यक्ष परमात्मानम् अधिकृत्य प्रणीतः ग्रन्थः रामायणम्। अर्जुनस्य समये, अर्जुनस्यापि शोकः आसीत्, अर्जुनस्य समये भगवान् श्रीकृष्णः प्रत्यक्षः आसीत्। तदधिकृत्य तत्र महिमा वर्तते भगवान् श्रीकृष्णस्य। एवं अत्रापि भागवतेपि भगवान् श्रीकृष्णः वर्तते, प्रत्यक्षः परमात्मा। अयं ग्रन्थः सूचयति यत् यः प्रत्यक्षः परमात्मा भवति, तस्य महिमा अस्माभिः विज्ञेयः। वचनामृते परीक्षितस्य आख्यानं संस्मृतमस्ति, यत् श्रीमद्भागवते वर्तते। शृंगी महर्षेः शापः भवति, अतः तत्कृते शुकदेवस्य उपदेशः। शुकदेवः परीक्षितं प्रति वदति, देह बुद्धिं परित्यज्य परम कल्याणाय साधनं कर्तव्यमिति सम्यक् उपदेशः वर्तते शुकदेवस्य। त्वं तु राजन् मरिष्येति पशुबुद्धिम् इमां जहि, न जातः प्रागभूतद्यः देहवत्वं न नक्ष्यसि, अहं ब्रह्म परम धाम ब्रह्माहं परमं पदम्, एवं समीक्ष्य चात्मानम् आत्मन्याधाय निष्कले इति शुकदेवस्य उपदेशः। अत्र अहं ब्रह्म परम धाम ब्रह्माहं परमं पदम् इत्यादि यः ब्रह्म शब्दः वर्तते, इदं ब्रह्म तत्त्वं न परेण ब्रह्मणा सह ऐक्यं वदति, अपितु अक्षरेण ब्रह्मणा सह इति संप्रदायः। राजा परीक्षित उपदेशं शृणोति। उपदेशं श्रुत्वा तस्य ज्ञानं जायते, भीतिः नश्यति। तस्य अनुभूतिः श्रीमद्भागवते द्वादश स्कन्धे वर्णिता वर्तते। परीक्षित वदति, भगवंस्तक्षकादिभ्यो मृत्युभ्यो न बिभेम्यहं, प्रविष्टो ब्रह्म निर्वाणम् अभयं दर्शितं त्वया शुकदेवेन परम कृपया मह्यम अभयं दर्शितम्, अतः अहं ब्रह्म निर्वाणं प्रविष्टः इत्यादि। शुकदेव विषयेपि वचनामृते बहु उक्तमस्ति। तत्र किञ्चित् पश्यामः। यद्यपि शुकदेवः आत्मा रामः आसीत्, तस्य आत्मनिष्ठा अद्भुता वर्तते, वैराग्यम् अद्भुतमस्ति।
जगति वासना न वर्तते तथापि भगवती दिव्य भावः अस्ति। सर्वान् नियमान् पालयति शुकदेवः तथापि भगवती दिव्य भावः। तदधिकृत्य श्लोकद्वयं यः वचनामृते दृश्यते। एकस्तु द्वितीय स्कन्धे वर्तते। परिनिष्ठितोऽपि नैर्गुण्ये उत्तम श्लोकलीलया गृहीत चेता राजर्षि आख्यानं यदधीतवान्। परिनिष्ठितोऽपि तत्र अपि करणं वर्तते। परिनिष्ठितः अपि आख्यानं यदधीतवान्। भगवतः लीला चरित्राणां गानम् अवश्यमेव कर्तव्यं, ज्ञानिभिः अपि कर्तव्यम् इत्यादि सूचना अत्र लभ्यते। आत्मा रामश्च मुनयो निर्ग्रन्थाप्युरुक्रमे कुर्वन्त्य हैतुकीं भक्तिम् इत्थं भूत गुणो हरिः इत्यादि ये शब्दाः सन्ति तत् शुकदेवम् आदाय वचनामृते उट्टङ्किताः वर्तन्ते। शुकदेवेन रासक्रीडायाः वर्णनं क्रियते परीक्षितं प्रति। शुकदेवः अद्भुतया रीत्या रासक्रीडायाः वर्णनं करोति दिव्येन भावेन। तस्य शङ्कैव नास्ति। मनसि आनन्दः वर्तते। यथा दिव्य चरित्राणां गाने आनन्दः वर्तते तथैव शुकदेवस्य मनुष्य चरित्राणां गानेपि आनन्दः वर्तते। मनुष्य चरित्र इत्युक्ते मनुष्य इव प्रतिभाति, किन्तु सर्वाण्यपि चरित्राणि दिव्यानि एव इति शुकदेवस्य मतिः वर्तते। शुकदेवः श्रावयति, राजानं परीक्षितं श्रावयति, किन्तु तदा परीक्षितः मनसि शङ्का भवति। परीक्षित वदति तदा, अयं परमात्मा तु यथा गीतायाम् उक्तं धर्म संस्थापनार्थाय संभवामि इति, तर्हि किमर्थं धर्मस्य लोपः क्रियते, नियमाः न पाल्यन्ते इति तस्य शङ्काः भवन्ति। सः वदति, संस्थापनाय धर्मस्य प्रशमाय इतरस्य च अवतीर्णो हि भगवान् अंशेन जगदीश्वरः। स कथं धर्मसेतूनां वक्ता कर्ताभिरक्षिता प्रतिपम् आचरेत् ब्रह्मन् परदाराभिमर्शनम्। प्रतिपम् आचरत् इति शंका भवति। अयमेव भेदः शुकदेवे एवं राज्ञे। राजा परीक्षित मनुष्य भावं पश्यति, शुकदेवः दिव्य भावं पश्यति। इदम् आख्यानं वचनामृते निरूपितं दिव्य भाव विषये। परमात्मनि दिव्य भावः आवश्यकः। जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्ता देहं पुनर्जन्म नैति मामेति सोजन इति गीतायाम् उक्तम्। अतः यदा एवं शंका क्रियते तदा शुकदेवः उत्तरति, यत् पाद पंकज पराग निषेव तृप्ता योग प्रभाव विधुताखिल कर्म बंधाः स्वैरं चरन्ति मुनयोपि न नह्यमानाः तस्येच्छया वपुषः उत एव बन्धः। न मां कर्माणि लिम्पन्ति न मे कर्म फले स्पृहा एवं यो भी जानाति तस्यापि कर्म बंधनं न भवति। कुतः भगवत् स्वरूपे इत्यादि अद्भुतं तत्र उद्धव विषये उक्तं वर्तते। शुकदेव विषये क्षम्यतां। तदनन्तरम् उद्धव विषयेपि बहु उक्तम्। अत्र उद्धवस्य तुलना कर्तुं शक्यते परीक्षिता सह। यथा राज्ञा श्रुतं रासक्रीडायाः वर्णनं शुकदेव मुखात्, किन्तु तस्य शंका जाता। उद्धवेनापि कुब्जया सह यत् चरित्रं वर्तते भगवतः श्रीकृष्णस्य, सः उद्धवः पश्यति, तत् चरित्रं पश्यति, सः तत्रैव आसीत्, किन्तु तस्य शंका न जाता। यथा श्रीमद्भागवते एव उक्तं वर्तते, अथ विज्ञाय भगवान् सर्वात्मा सर्वदर्शनः सैरन्ध्र्याः कामतप्तायाः प्रियम् इच्छन् गृहं ययौ। यदा गृहं ययौ, भगवान् यदा गृहं ययौ तदा उद्धवः अपि आसीत्।
किंतु तस्य शंका न जाता। भगवत स्वरूपे शंका न कर्तव्या। दिव्यम तत्स्वरूपम न लौकिकम अवजानन्ति मां मूढ़ाः मानुषीं तनुमाश्रितम् परम भावम अजानन्तो मम भूत महेश्वरम इति भगवद्गीतायाम् उक्तमस्ति। अयम् उद्धवः ज्ञानी अस्ति, शास्त्रज्ञः वर्तते, श्रोत्रियः वर्तते, ब्रह्मनिष्ठः वर्तते, तथापि याः गोप्यः सन्ति तासां महिमा वर्तते। दासानमपि दासः। भगवद्दासत्वस्य लक्षणं किम्? यः भगवद्दासानामपि दासः भवितुम् अर्हति सः यथार्थतया भगवतः महिमानं जानाति। उद्धवस्य तथा मतिः वर्तते। भगवतः महिमा तु अस्ति एव। उद्धवस्य हृदये भगवतः महिमा तु वर्तते एव, किन्तु ये भगवतः भक्ताः सन्ति तेषामपि महिमा वर्तते। पश्यन्तु श्रीमद्भागवते उद्धवः गोपीनां महिमानं जानाति, हृदयेन जानाति, स्पष्टतया जानाति। तत्र उद्धवस्य वाक्यमस्ति, आसामहो चरणरेणुजुषामहं स्याम् वृन्दावने किमपि लतौषधीनां या दुस्त्यजं स्वजनम् आर्यपथं च हित्वा भेजुर्मुकुन्द पदवीं श्रुतिभिर्विमुख्याम्। अद्भुतमिदं पद्यम्। याः गोप्यः दुस्त्यजं स्वजनम् आर्यपथं च। आर्यपथ त्यागे बहु क्लेशः वर्तते, नैव कर्तव्य, किन्तु यदा भगवान् वर्तते, भगवतः कृते किं कर्तव्यं? भगवान् एव सर्वस्वम् इति गोपीनाम् आशयः। तदा उद्धवः गोपीनां महिमानं जानाति। भगवत् स्वामिनारायण पादैः उक्तं, यथा उद्धवः भक्तानां महिमानं जानाति तथैव अस्माभिरपि भक्तानां महिमा अवगन्तव्यः इति। यदा गोपीनां विषयः आगच्छति तदा श्रीमद्भागवते दशम स्कन्धे अद्भुतं वर्णनमस्ति। गोपीनां चरितं वर्तते, भगवतः श्रीकृष्ण चरित्राणि वर्तन्ते। तत्र वचनामृते गोपीनाम् उदाहरणं दत्तं, महात्म्य सहिता भक्तिः कथं कर्तव्या इति। भक्तिः तु वर्तते, किन्तु महात्म ज्ञान सहिता भक्तिः कर्तव्या। महात्म ज्ञान युक्त भूरि स्नेहो भक्तिश्च माधवे। महात्म ज्ञान युक्त भूरि स्नेहः भक्तिः भवति इति सर्वेषामपि भक्ति संप्रदायानां सिद्धान्तः। तत्र गोप्यः उदाहरणं भवति। एवमेव भगवत् स्वामिनारायण पादैः उक्तं, गोपीनां भक्ति ईदृशी विशिष्टा आसीत् यत् तत्र आत्मनिष्ठा वैराग्यं सहजतैव अन्तर्भवति। यदा स्नेहः उत्कृष्टः भवति, समुत्कृष्टः भवति, काष्ठां गच्छति, तादृशे स्नेहे आत्मनिष्ठा वा वैराग्यं वा इतरे वा धर्माः सहजतया तत्र अन्तर्भवन्ति। न तु धर्मलोपः क्रियते, किन्तु सहजतया अन्तर्भवन्ति। तत्र धर्मपालने क्लेशः न भवति, आत्मविचारे क्लेशः न भवति। तत्र देहानां यानि दुःखानि तेषां सहजतया सहनं भवति यदा महात्म्य सहिता भक्तिः वर्तते। तत्र गोपीनाम् उदाहरणं दत्तमस्ति। प्रेम लक्षणा भक्तिः इत्यपि शब्दः वर्तते। अन्यच्च अत्र एवम् उच्यते, गोपीभिः सम्यक्तया भगवतः श्रीकृष्णस्य आज्ञायाः पालनं कृतमस्ति। कदापि भगवतां यः अभिप्रायः वर्तते तद्विरुद्धं कार्यं नैव कृतं गोपीभिः इत्युच्यते। यथा श्रीकृष्ण बलरामयोः
मथुरायां प्रति प्रस्थानं भवति तदा विरहकातरः गोपयः सन्ति, तथापि भगवतः कृष्णस्य आदेशः अस्ति इति कृत्वा ताः सर्वापि पुनः प्रत्यागच्छन्ति। तद् श्रीमद्भागवते उक्तमस्ति, गोप्यश्च दयितं कृष्णम् अनुव्रज्यानुरञ्जिताः प्रत्यादेशं भगवतः काङ्क्षन्त्यश्चावत स्थिरे। प्रेम तु तथैव वर्तते, भगवान गच्छति, यद्यपि दुःखं भवति, किन्तु गोप्यः आज्ञायाः पालनं कुर्वन्ति। पश्यन्ति, यावत् आलक्ष्यते केतुः यावद् रेणुरथस्य च अनुप्रस्थापितस्यात्मानो लेख्यानीवोपलक्षिता। meters above sea level is the second highest mountain on earth after Mount Everest. एवं अत्र गोपीनां वर्णनमस्ति। तदनन्तरम् एकः अपरमपि आख्यानमस्ति भरतस्य। वचनामृते यद् भरतस्य आख्यानमस्ति तद् आख्यानार्थम् एकः शब्दः प्रयुज्यते वचनामृते, चमत्कारी आख्यानम् इति। आश्चर्यकारी इदम् आख्यानम्। किमर्थम् आश्चर्यकारी इत्युच्यते? यद्यपि भरतः भगवत् भक्त्यर्थं भजनार्थं राज्यं परित्यज्य वनं गतः। वैराग्यस्य उत्तमम् उदाहरणं, राज्यं परित्यज्य वनं गतः, किन्तु तदा तत्र तस्य मृगे बन्धनं भवति। सद्विचारेण गतं, राज्यं त्यक्तं, सद्विचारेण त्यक्तं, किन्तु त्यागानन्तरमपि मनसः विश्वासः न कर्तव्यः। तस्य कदाचित् कुत्रचित् बन्धनं भवति, यथा भरतस्य बन्धनं जातं। तत्र भागवते एवं लिखितमस्ति, नूनं ह्याद्याः साधवः उपशमशीलाः कृपणसुरदः एवं विधार्थे स्वार्थान् अपि गुरुतरान् उपेक्षन्ते। गुरुतरान् स्वार्थान् अपि उपेक्षन्ते। के उपेक्षन्ते? न सामान्याः जनाः, आर्याः, साधवः, उपशमशीलाः, किन्तु कृपणहृदयाः। एवं विधार्थे यदा दयायाः प्रसङ्गः आगच्छति, दया इति गुणः यद्यपि भक्तानामपि दया भवत्येव, सः सद्गुणः, किन्तु यदि भगवद् भजने दया विघ्नकारिणी भवति तदा विचारः कर्तव्यः। अतः इदं चमत्कारिकम् आश्चर्यकारकं व्याख्यानम् इति भगवता स्वामिनारायणेन उक्तमस्ति। तदनन्तरम् अयमेव भरतः जडभरतरूपेण आगच्छति इत्यादि आख्यानं तत्र भागवते वर्तते। बलिराजायाः आख्यानमपि वचनामृते वर्णितमस्ति। तत्र सिद्धान्तद्वयम् उक्तं वर्तते, यद् बलिराजा वशं करोति परमात्मानं, भक्त्या वशं करोति, अतः तस्य बन्धने भगवान् आगच्छति। तथा अस्माभिः अपि तथा भक्तिः कर्तव्या यथा भगवान् वशे आगच्छति। अन्यच्च यथा श्रुतौ उक्तमस्ति, अणोः अणियान् महतो महीयान् इति। महतो महीयान् इति यत् स्वरूपमस्ति तत् सामर्थ्यं भगवती वर्तते। तद् यथा भगवता वामनेन तत्र विराट स्वरूपं दर्शितम् इत्यादि अत्र उक्तमस्ति। तत्र बलिराज्ञः स्तुतिः अपि अद्भुता वर्तते। प्रह्लादस्य आख्यानमपि अद्भुतमस्ति। इदानीमेव अस्माभिः तद् आख्यानं श्रुतं। तत्र सप्तमस्कन्धे यत् प्रह्लादस्य आख्यानमस्ति तत्र एवम् उक्तं भगवता स्वामिनारायणपादैः, तेन प्रह्लादेन नारदस्य आज्ञायाः पालनं कृतं। भगवतः भक्ति सम्यक् भगवतः भक्ति कृता। अतः भक्ति बलेन यद्यपि देशकालादीनां वैपरीत्यम् आसीत्, काठिन्यम् आसीत्, तथापि तस्य रक्षा जाता इत्यादि विषयाः तत्र निरूपिताः। ध्रुवविषयेपि आख्यानम् उक्तमस्ति वचनामृते। तस्य अद्भुता प्रार्थना वर्तते, योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां
संजीवयत्यखिल शक्तिधर स्वधाम्ना अन्यांश्च हस्तचरण श्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम् इत्यादि। गजेन्द्र मोक्षस्य आख्यानस्य वर्णनं वर्तते। अजामिलाख्यानं यत् षष्ठे स्कन्धे वर्तते अजामिलस्य, तत्र भगवतः नामस्मरणेन मोक्षः भवति इति यः वैदिकः सिद्धान्तः, तदर्थम् इदम् आख्यानम् उपवर्णितमस्ति। कान्यकुब्जे द्विजः कश्चित् दासीपतिः अजामिलः नाम्ना नष्ट सदाचारो दास्याः संसर्गदूषितः, तस्य प्रवयसः पुत्रा 10, तेषां तु योगमः बालो नारायणो नाम्ना पितृश्च दयितो भृशम्, सबद्ध हृदयस्तस्मिन् अर्भके कलभाषिणी निरीक्षमाणस्तल्लीलां मुमुदे जरठो भृशम्। तत्र अतीव आसक्तिः आसीत् नारायणे, दशमे पुत्रे। पुनः पुनः तस्य नाम सहजतया एव भगवन् नामस्मरणं भवति। यद्यपि अजामिलस्य मनसि तु पुत्रः एव आसीत्, किन्तु केवल नामस्मरणेनापि तस्य मोक्षः अभवत् इति भागवते यथा वर्णितं। भुञ्जानः प्रपिबन् खादन् बालकं स्नेहयन्त्रितः भोजयन् पाययन् मूढो न वेदागतम् अंतकम् इत्युक्ते कालः। स एवं वर्तमानोऽग्नो मृत्युकाले उपस्थिते मतिं चकार तनये बाले नारायणाह्वये। हे नारायण, हे नारायण, हे पुत्र इति तस्य मतिः आसीत्। किन्तु ये दूताः आसन् तेषां मनसि जातं दूरे क्रीडनकासक्तं पुत्रं नारायणाह्वयं प्लावितेन स्वरेणोच्चैः आजुहावाकुलेन्द्रियः निशम्य म्रियमाणस्य मुखतो हरिकीर्तनं भर्तुर्नाम महाराज पार्षदाः सहसा पतन्। एवं यद् भागवते उक्तमस्ति तदधिकृत्य भगवतः नाम स्मरणेन मोक्षः भवति इति वचनामृते कीर्तितमस्ति। चित्रकेतोः आख्यानं यत् षष्ठे स्कन्धे वर्तते तस्यापि उल्लेखः वर्तते। तेन त्यागः कृतः। यदि भगवती परमानन्दः नास्त्येव न चेत्, यदि भगवती परमसुखं न चेत् तर्हि किमर्थं चित्रकेतुः त्यागं कुर्यात् इति वाक्यं वर्तते वचनामृते। चित्रकेतु एव वृत्रासुरः भवति इति भागवते उक्तं, तथापि तस्य ज्ञानं न गतं। तस्य ज्ञानं तु आसीदेव, किमर्थम् इदं जातम् इत्यादि, पुनः तस्य पुण्यं भवति इत्यादि यत् चित्रकेतोः आख्यानमस्ति तस्यापि उल्लेखः वर्तते। अन्येपि विषयाः, बहवः विषयाः वचनामृते निरूपिताः ये भागवत संगताः वर्तते। यथा भगवतः महिमा, तत्र वेदानां प्रधान प्रतिपाद्य विषयः परमात्मैव वर्तते। यथा गीतायाम् उक्तं वेदैश्च सर्वैः अहमेव वेद्यः इत्यादि रीत्या नारायणः एव वेदस्य परमः विषयः इति अधिकृत्य ये शब्दाः सन्ति तस्य उल्लेखः वचनामृते वर्तते। यथा प्रथम स्कन्धे एव उक्तं वासुदेव परा वेदा वासुदेव परा मखः वासुदेव परा योगा वासुदेव परा क्रियाः वासुदेव परं ज्ञानं वासुदेव परं तपः वासुदेव परो धर्मो वासुदेव परा गतिः। एवं द्वितीय स्कन्धेपि नारायण परा वेदाः देवा नारायणाङ्गजाः नारायण परा लोका नारायण पराः मखाः नारायण परो योगो नारायण परं तपः नारायणं परं ज्ञानं नारायण परा गतिः इत्यादि। श्रीमद् भागवते आश्रयस्य महिमा वर्तते। आश्रय, भगवदाश्रयः। सर्वेषामपि वैदिक संप्रदायानाम् अयं सिद्धान्तः भगवदाश्रयः अनिवार्यः। यद्यपि द्वितीय स्कन्धे वर्णितमत्र दश सिद्धान्ताः वर्णिताः भागवते। यथा शुकः वदति अत्र सर्गो विसर्गश्च स्थानं पोषणमुतयः मन्वन्तरेषानुकथा निरोधो मुक्तिराश्रयः इति 10 विषयाः भागवते निरूपिताः। सर्गः, विसर्गः, स्थानं,
पोषणम ऊतयः मन्वन्तरेशानुकथा निरोधः मुक्तिः आश्रयः इति। अनन्तरेव श्लोके स्पष्टं कृतं दशमस्य विशुद्ध्यर्थं नवानाम् इह लक्षणं वर्णयन्ति महात्मानः श्रुतेनार्थेन चाञ्जसा इत्यादि। आश्रयस्य महात्म्यमस्ति भगवदाश्रयः अनिवार्यः मुख्यश्च वर्तते। अयं सिद्धान्तः परब्रह्मणा स्वामिनारायणेनापि स्वीकृतः। क्वचित् विशिष्टार्थाः अपि कृताः। यथा श्रीमद्भागवत तृतीय स्कन्धे उक्तं वर्तते यश्च मूढतमो लोके यश्च बुद्धेः परं गतः तावुभौ सुखमेधेते क्लिश्यन्त्यन्तरितो जनः। वयं सर्वे अन्तरिताः अतः क्लिश्यामः। अत्र मूढ शब्दस्य अर्थः क्रियते। मूढः इत्युक्ते न तु अज्ञानी किन्तु विश्वासु भक्तः। स अज्ञानी नास्ति किन्तु तस्य विश्वासः वर्तते, श्रद्धा वर्तते। यः परम श्रद्धावान् भवति सः अत्र मूढः इति अत्र विशिष्टार्थः कृतः। एवं भक्तस्य महिमा यथा भागवते वर्णितः तदपि अधिकृत्य भागवतस्य प्रमाणम् अत्र वचनामृते दत्तं वर्तते। यथा ब्रह्मा वदति दशमाध्याये अहो भाग्यं नंदगौप वजौकसां यन्मित्रं परमानंदं पूर्णं ब्रह्म सनातनम्। नंद गौप वजौकसां अहो भाग्यम इति ब्रह्मा वदति। किं तात्पर्यं? यत्र भगवान् प्रत्यक्षः वर्तते, प्रकटः वर्तते, सा भूमिः, ते जनाः भाग्यवन्तः। भगवत् संबंधस्य अयं महिमा वर्तते श्रीमद्भागवते। एवमेव तत्र महान् विषयः यः भागवते वर्तते, यस्य उल्लेखः वचनामृते कृतः, सः साधोः महिमा, सतां महिमा, महापुरुषस्य महिमा, सज्जनानां महिमा। तत्र 30 लक्षणानि उक्तानि सन्ति श्रीमद्भागवते। सत्यं शौचं दया क्षान्तिः त्यागः संतोष आर्जवं शमो दमस्तपः साम्यं तितिक्षोपरतिश्रुतं ज्ञानं विरक्ति ऐश्वर्यं शौर्यं तेजो बलं स्मृतिः स्वातन्त्र्यं कौशलं कान्तिर्धैर्यं मार्दवमेव च प्रागल्भ्यं प्रश्रयः शीलं सह ओजो बलं भगः गांभीर्यं स्थैर्यमास्तिक्यं कीर्तिमानो नहंकृतिः। एते चान्ये च, न केवलम् एते एव गुणाः, एते चान्ये च भगवन्नित्याः यत्र महागुणाः। भगवन्नित्याः, भगवती एते सर्वेपि गुणाः नित्याः सन्ति, अस्माभिः सम्पादनीयाः। तदेव उक्तमत्र एते चान्ये च भगवन्नित्याः यत्र महागुणाः प्रार्थ्याः महत्त्वमिच्छद्भिः न वियन्ति स्म कर्हिचित्। ते प्रार्थ्याः, इच्छनीयाः इत्यादि। एतेव सद्गुणाः साधोः भवन्ति इति परब्रह्मणा स्वामिनारायणेन उक्तम्। तत्र सत्समागमस्य साधूनां महिमा एवम् उपवर्णितः श्रीमद्भागवते। न ह्यं मयानि तीर्थानि न देवा मृच्छिलामयाः ते पुनन्त्युरुकालेन दर्शनाद् एव साधवः। ये साधवः इदृक् गुणयुक्ताः सन्ति, सत्यं शौचं दया क्षान्तिः इत्यादि ये गुणाः प्रोक्ताः, तादृश गुणयुक्ताः ये साधवः, तेषां दर्शनादेव, तेषां दर्शनमात्रेण अस्माकं मोक्षः कल्याणं भवति इति भागवते उक्तं। तस्य उल्लेखः वचनामृते वर्तते। विशेषतः एतादृशे साधौ महापुरुषे सत्पुरुषे आत्मबुद्धिः प्रीतिः कर्तव्या इति सिद्धान्तः उद्घोषितः। यथा श्रीमद्भागवते दशमस्कन्धे उक्तमस्ति यस्यात्मबुद्धि कुणपे त्रिधातुके स्वधीः कलत्रादिषु भौम्य इज्यधीः यत्तीर्थबुद्धिः सलिलेन कर्हिचित् जनेष्वभुग्नेषु स एव गोखरः। यथा अस्माकं तत्र तत्र बुद्धिः वर्तते, यथा सलिले तीर्थबुद्धिः, एवं यस्य महापुरुषे आत्मबुद्धिः प्रीतिः न भवति
भगवतः भक्तेषु प्रीतिः न भवति स एव गोखरः इति दशमस्कन्धे उक्तम्। एवमेव तत्र तृतीयस्कन्धे देवहूत्याः आख्यानम् आगच्छति। तत्र कपिलः वदति प्रसङ्गमजरं पाशम् आत्मनः कवयो विदुः स एव साधुषु कृतो मोक्षद्वारम् अपावृतम्। कस्य मोक्षद्वारम् अपावृतं भवति इति भागवते उक्तम्। प्रसङ्गम् अजरं पाशम् आत्मनः कवयो विदुः साधुषु कृतः, सज्जनेषु महापुरुषेषु सत्सु एतादृशः प्रसङ्गः यदा क्रियते, उत्कृष्टा प्रीतिः क्रियते, तदा मोक्षस्य द्वारम् अपावृतं भवति इति यद् भागवते उक्तं तदेव वचनामृतेऽपि उक्तं वर्तते। नवधा भक्तेः वर्णनमपि कृतं। श्रवणं कीर्तनं विष्णुस्मरणं पादसेवनम् अर्चनं वन्दनं दास्यं सख्यम् आत्मनिवेदनम् इत्यादि। एवं भक्तेः निरूपणानन्तरं वैराग्यस्यापि यद् निरूपणं वर्तते वचनामृते, तत्र प्रलयचतुष्टयस्य वर्णनं श्रीमद्भागवते वर्तते। तद्वर्णनम् अधिकृत्य अत्र वैराग्यसम्पादनार्थं प्रलयस्य नित्यप्रलयः, नैमित्तिकप्रलयः, प्राकृतप्रलयः एवं आत्यन्तिकः प्रलयः इत्यादि विषयाः वचनामृतेऽपि चर्चिताः। साधना विषये मनसः विश्वासः न कर्तव्यः इति भागवते उक्तमस्ति पंचमस्कन्धे। मनसः कदापि विश्वासः न कर्तव्यः। तत्र एवम् उक्तमस्ति भागवते न कुर्यात् कर्हिचित् सख्यं मनसि यनवस्थिते यद् विश्रम्भात् चिराच्चीर्णं च स्कन्द तप ऐश्वरम् नित्यं ददाति कामस्य छिद्रं तमनुयैरयः योगिनः कृतमैत्रस्य पत्युर्जायेव पुंश्चली। मनसः कदापि विश्वासः न कर्तव्यः। नियमः पाल्याः, अभिमानः न कर्तव्यः। अहं नियमान् पालयामि अतः मम कदापि दोषः न भवति, मम कदापि विघ्नं न भविष्यति, तथा कदापि मनसः विश्वासः न कर्तव्यः इति भागवते यदुक्तं तद्वचनामृते स्मृतं वर्तते। विषयाणां त्यागः कर्तव्यः ययातेः आख्यानं नवमस्कन्धे वर्तते। स्पष्टमुक्तं ययातिः वदति न जातु कामः कामानाम् उपभोगे न शाम्यति हविषा कृष्णवर्त्मेव भूय एवाभिवर्तते। पुनः पुनः उपभोगाः उपभज्यन्ते चेत्, त्यागः एव न क्रियते चेत् तत्र पुनः पुनः वासना वर्धते, विकारः वर्धते। अतः यथा गीतायाम् उक्तं प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते इत्यादि रीत्या यद् भागवते उक्तं ययाति आख्यान माध्यमेन तदत्रापि वचनामृते स्मृतमस्ति। तत्त्वज्ञानस्य केचन विषयाः सन्ति, यथा उत्पत्तिसर्गः सृष्टि विषयकः कश्चित् विचारः भागवते आगच्छति, तस्यापि चर्चा विमर्शः वचनामृते कृतः। यथा तृतीय स्कन्धे विराट यत् शरीरं वर्तते ततः अस्याः सृष्टेः आरम्भः भवति। तत्र एवम् उक्तं यद्यपि शरीरम् उत्पन्नम् इन्द्रियाणि अपि आगतानि, किन्तु यदा वासुदेवस्य प्रवेशः जातः तदेव सर्वं सजीवनं जातमिति। यथा श्रीमद्भागवते उक्तं वह्निर्वाचा मुखं भेजे नोदतिष्ठत् विराट तदा। यद्यपि वह्निः वाचा मुखं भेजे तथापि नोदतिष्ठत् तदा विराट। घ्राणेन नासिके वायुः नोदतिष्ठत् तदा विराट। अक्षिणी चक्षुषादित्यो नोदतिष्ठत् विराट तदा। श्रोत्रेण कर्णौ च दिशो नोदतिष्ठत् विराट तदा इत्यादि यदुक्तं तदाधारीकृत्य यदा चेतनस्य प्रवेशः भवति, यदा भगवतः अनुप्रवेशः भवति, तदेव सर्वं सजीवनं भवति इति सिद्धान्तः अत्र निरूपितं। वेदस्तुतेः ये अध्यायाः सन्ति तत्र किमर्थं सृष्टिः कृता, तदनन्तरं किमर्थम् अयं देहः निर्मितः भगवता तदपि वर्णितं। यस्य स्मरणं वचनामृते कृतमस्ति बुद्धीन्द्रिय मन प्राणान् जनानाम् असृजत् प्रभुः मात्रार्थं च भवार्थं च यात्मने कल्पनाय च मोक्षाय इदं शरीरमस्ति। क्षणभङ्गुरः दुर्लभो मानुषो देहो देहिनां क्षणभङ्गुरः तत्रापि दुर्लभं मन्ये वैकुंठ प्रिय दर्शनम इत्यादि दुर्लभत्वं यद् वर्णितं
किमर्थमस्य देहस्य सृष्टिः इत्यादि। एवं सत्संगस्य महात्म्यं सत्संगः कर्तव्यः, सतां संगः कर्तव्यः, सत्यस्य आत्मनः संगः कर्तव्यः, सत्यस्य परमात्मनः संगः कर्तव्यः, सत्यस्य शास्त्रस्य संगः कर्तव्यः। एवं रीत्या सत्संगस्य व्याख्यानं स्वामिनारायण संप्रदाये परब्रह्मणा भगवान् स्वामिनारायण भगवता स्वामिनारायणेन कृतमस्ति। अयं सत्संगस्य महिमा श्रीमद्भागवते यः उक्तः तस्य स्मरणं कृतं। न रोदयति मा योगो न सांख्यं धर्म एव च, न स्वाध्यायस्तपस्त्यागो नेष्टा पूर्तं न दक्षिणा, व्रतानि यज्ञश्छन्दांसि तीर्थानि नियमा यमाः, यथा वरुन्धे सत्संगः सर्वसंगापहो हि मा। सर्वसंगापहः सत्संगः इति सत्संगस्य माहात्म्यमस्ति। एवं बहवः विषयाः ये श्रीमद्भागवते सन्ति तेषाम् उल्लेखः वचनामृते कृतः। यद्यपि वचनामृतस्य दर्शनदृष्ट्या वेदान्तदृष्ट्या प्रधान प्रतिपाद्य विषयः अक्षर पुरुषोत्तम दर्शनमिति। यथा सर्वेष्वपि भक्ति संप्रदायेषु भक्तिः सर्वैः स्वीकृता, तथापि क्वचित् विशिष्टाद्वैतस्य प्रतिपादनं, क्वचित् द्वैतस्य प्रतिपादनं, द्वैताद्वैतस्य प्रतिपादनं, अचिन्त्य भेदाभेदस्य प्रतिपादनं तत्र तत्र साधन भेदेन अन्यत्र लक्षण भेदेन भवति, किन्तु सच्छास्त्राणि तान्येव शब्दास्तु ते एव। एवं अत्र वचनामृते अक्षर पुरुषोत्तम दर्शनस्य यद्यपि निरूपणं कृतं, किन्तु भक्तेः गरीयस्त्वं धर्मादीनाम् अपेक्षा इत्यादि ये अस्माकं वैदिकाः सनातनाः सिद्धान्ताः सन्ति तेषां प्रतिपादनं कृतमस्ति। एवं अद्य मया यथा अहम् आदिष्टः तद् आदेशानुसारं भागवत संदर्भाणां वचनामृते यथा निरूपणमस्ति तद् यथामति मया अत्र प्रदर्शितम्। अहम् अत्र आयोजकानाम् आभारं मन्ये, विशेषतः पेजावर स्वामिनाम् आभारं मन्ये, ये इदानीं पेजावर स्वामिनः सन्ति। विश्वेशतीर्थ स्वामिपादाः तेषां बहुवारम् अस्माभिः दर्शनं कृतम्। अस्माकं संस्थया सह विश्वेशतीर्थ स्वामिपादानाम् अतीव गाढः सम्बन्धः आसीत्। इदानीमपि ये स्वामिपादाः सन्ति तेषामपि अतीव गाढः सम्बन्धः अस्माभिः सह वर्तते एव। एवं अस्माभिः सर्वैः सह मिलित्वा वैदिकस्य सनातनस्य धर्मस्य सिद्धान्तस्य उद्धारः कर्तव्यः इति सम्प्रार्थ्य प्रणमामि विरमामि च। ओम शान्तिः शान्तिः शान्तिः। महामहोपाध्यायैः साधु भद्रेशदास श्रीमच्चरणैः स्वामिनारायण वचनामृते श्रीमद्भागवत उपाख्यानानां कथं वा उल्लेखः अस्ति इति अयमंशः एकस्यां होराय कथं वा संगृहीतः इति तु अस्माभिः इदानीमपि न ज्ञायते। यतः अहमपि के वा अंशाः स्वामिपादैः अत्र व्याख्याने निरूप्यन्ते इति अहं लिखितुम् आरब्धवान्, किन्तु न पारङ्गतवान्। तादृशाः बहवः विषयाः अत्र श्रीचरणैः निरूपिताः सन्ति। यथा दासः, को वा दासः भवति, न केवलं परमात्मनः भक्तः एव दासः भवति, परमात्मनः दासस्य अहं दासः इति यः चिन्तयति सः दासः भवति। यथा उक्तम्, अहं हि नारायण दास दास तद्दास दासस्य च दास दासः इत्येवं रीत्या निरन्तरं दासानुदास चिन्तनं करणीयम् इति शास्त्रेषु यन्निरूपितमस्ति तत् कथं वा वचनामृते निरूपितम् इत्यादयः विषयाः। विशिष्य भक्तेः पारम्यं माहात्म्यज्ञानपूर्विका दृढः स्नेहः एव भक्तिर्भवति।
तादृशीं भक्तिं तत्र गोप्यः प्रदर्शयामासुः। प्रसंगात् नैके विषयाः भरतस्य वा भवतु, एवं तत्र उद्धवस्य आख्यानम्, अजामिलस्य उपाख्यानं, नारायणः सर्ववेदैः प्रतिपाद्यः इत्यादयः विषयाः, नैके विषयाः तत्र निरूपिताः। के वा विषयाः निरूपिताः, कथं वा निरूपिताः इति कथं वक्तुं प्रभवामि। किन्तु एकं विषयं तु उद्धृत्य वदामि, ते पुरन्त्युरुकालेन दर्शनादेव साधवः। ये साधु भद्रेशदास स्वामी चरणादृश सदृशाः जनाः ते दर्शनादेव अस्मान् पुनन्ति। तत्तादृशाः श्रीचरणाः अस्माकं पुरस्तात् अद्य अन्तर्जालमाध्यमेन ते साक्षात्कृताः। प्रायः एतादृशेषु विषयेषु व्याख्यानेषु ते अतीव श्रद्धाम् आदधति। यत्र कुत्रापि एतादृशाः विचाराः प्रवर्तन्ते चेत् ते अत्यन्त बहुमानेन अस्माकं प्रार्थनां स्वीकृत्य तत्र आगच्छन्ति। तत्र सर्वत्र प्रचलन्तः तत्र स्वामिनारायण दर्शनम्, अक्षरपुरुषोत्तम दर्शनस्य संस्थापनमपि ते कुर्वन्ति। इदानीं करोनाकारणतः ते एकत्र उपविष्टाः बद्धाश्च, नो चेत् सर्वत्र यथा अहं दृष्टवान् तत्र तिरुपतिं प्रति गताः तत्रत्यैः पण्डितैः साकं संवादं कृत्वा अन्य दर्शनानाम् एवं स्वामिनारायण संप्रदाय दर्शनस्य च कथं वा साम्यं कथं वा भेदः इत्यादयः नैके विषयाः श्रीमच्चरणैः तत्र चर्चिताः इति। एतादृशाः पुण्यभाजः श्रीचरणाः अद्य आगत्य एकघण्टां यावत् नैके विषयान् तत्र निरूपितवन्तः इति कारणेन श्रीचरणानां चरणनलिनयोः तत्र सभक्तिश्रद्धं साष्टाङ्गपादं प्रणिपत्य उभाभ्यामपि संस्थाभ्यां भूरिशः अनन्तान् धन्यवादान् अहं वितरामि। बहवः श्रोतारः अपि भवतां कृते धन्यवादान् चाट् बाक्स् मध्ये वितरन्तः सन्ति इति पुनः अहं ज्ञापयामि। अद्यतनं कार्यक्रमम् अहम् अत्र शान्तिमन्त्र घोषम् उद्घुष्य समापयामि। पुनः अद्य ये व्याख्यातारौ स्तः प्रोफेसर रामविठलाचार्य महोदयः एवं महामहोपाध्यायः साधु भद्रेशदास स्वामीजी वर्यः अनयोः विदुषोः कार्तज्ञं पुनः निवेद्य कार्यक्रममिमं समापयामि। सर्वेऽपि सुखिनः सन्तु, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्, मा कश्चित् दुःखभाग् भवेत्। जयतु संस्कृतं, जयतु भारतं। पुनः श्वः सर्वे 3 मिलामः। श्वः कार्यक्रमे भवतां समेषां हार्दं स्वागतं व्याहृत्य अहम् इदानीम् इमं कार्यक्रमं समापयामि। सर्वेभ्यः श्रोतृभ्यः, उपस्थितेभ्यः विद्वत्पल्लजेभ्यः, व्याख्यातृभ्यां च पुनः पुनः नमो नमः। नमो नमः। नमो नमः। नमो नमः। सर्वेभ्यो नमो नमः। नमो नमः महोदय, सर्वेभ्यो नमो नमः। श्रीचरणाः नूनम् अनुगृहीताः। अति आनन्दितोऽस्मि, धन्योऽस्मि, सन्तुष्टः। सर्वेभ्यो नमो नमः।